कृष्णयजुर्वेद तैतरीयशाखायां षष्ठकाण्डे प्रथमप्रश्नस्य घनपाठः आरम्भः। प्राचीनवगुंशं करोति करोति प्राचीनवगुंशं प्राचीनवगुंशं करोति देवमनुष्यादेव मनुष्याः करोति प्राचीनवगुंशं प्राचीनवगुंशं करोति देवमनुष्याः प्राचीनवगुंशमिति प्राचीनवगुंशम् करोति देवमनुष्यादेवमनुष्याः करोति करोति देवमनुष्यादिशो दिशो देवमनुष्याः करोति करोति देवमनुष्यादिशः देवमनुष्यादिशो दिशो देवमनुष्यादेवमनुष्यादिशो विविदिशो देवमनुष्यादेवमनुष्यादिशो वि देवमनुष्यादिति देव मनुष्याः दिशो विविदिशो दिशो व्यभजन्त भजन्त विदिशो दिशो व्यभजन्त व्यभजन्त भजन्त विव्यभजन्त प्राचीम् प्राचीमभजन्त विव्यभजन्त प्राचीम् अभजन्त प्राचीम् प्राचीमभजन्त भजन्त प्राचीम् देवा देवा प्राचीमभजन्त भजन्त प्राचीम् देवाः प्राचीन् देवा देवाः प्राचीम् प्राचीन् देवा दक्षिणा दक्षिणा देवाः प्राचीम् प्राचीन् देवा दक्षिणा देवा दक्षिणा दक्षिणा देवा देवा दक्षिणा पितरः पितरो दक्षिणा देवा देवा दक्षिणा पितरः दक्षिणा पितरः पितरो दक्षिणा दक्षिणा पितरः प्रतीचीम् प्रतीचीम् पितरो दक्षिणा दक्षिणा पितरः प्रतीचीम् पितरः प्रतीचीम् प्रतीचीम् पितरः पितरः प्रतीचीम् मनुष्या मनुष्याः प्रतीचीम् पितरः पितरः प्रतीचीम् मनुष्याः प्रतीचीम् मनुष्या मनुष्याः प्रतीचीम् प्रतीचीम् मनुष्या उदीचीमुदीचीम् मनुष्याः प्रतीचीम् प्रतीचीम् मनुष्या उदीचीम् मनुष्या उदीचीमुदीचीम् मनुष्या मनुष्या उदीची गो रुद्रा रुद्रा उदीचीम् मनुष्या मनुष्या उदीची गो रुद्रा उदीची गो रुद्रा रुद्रा उदीचीमुदीची गो रुद्रा यद्यद्रुद्रा उदीचीमुदीची गो रुद्रा यत् रुद्रा यद्यद्रुद्रा रुद्रा यत् प्राचीनवगुंशम् प्राचीनवगुंशम् यद्रुद्रा रुद्रा यत् प्राचीनवगुंशम् यत्प्राचीनवगुंशम् प्राचीनवगुंशम् यद्यत्प्राचीनवगुंशम् करोति करोति प्राचीनवगुंशम् यद्यत्प्राचीनवगुंशम् करोति प्राचीनवगुंशम् करोति करोति प्राचीनवगुंशम् प्राचीनवगुंशम् करोति देवलोकम् देवलोकम् करोति प्राचीनवगुंशम् प्राचीनवगुंशम् करोति देवलोकम् प्राचीनवगुंशमिति प्राचीनवगुंशम् करोति देवलोकम् देवलोकम् करोति करोति देवलोकमेवैव देवलोकम् करोति करोति देवलोकमेव देवलोकमेवैव देवलोकम् देवलोकमेव तत्तदेव देवलोकम् देवलोकमेव तत् देवलोकमिति देवलोकम् एव तत्तदेवैव तद्यजमानो यजमानस्तदेवैव तद्यजमानः तद्यजमानो यजमानस्तत्तद्यजमान उपावर्तत उपावर्तते यजमानस्तत्तद्यजमान उपावर्तते यजमान उपावर्तत उपावर्तते यजमानो यजमान उपावर्तते परिपर्युपावर्तते यजमानो यजमान उपावर्तते परि उपावर्तते परिपर्युपावर्तत उपावर्तते परिश्रयति श्रयति पर्युपावर्तत उपावर्तते परिश्रयति उपावर्तत इत्युपावर्तते परिश्रयति श्रयति परिपरिश्रयत्यन्तर्हितोऽन्तर्हितश्रयति परिपरिश्रयत्यन्तर्हितः श्रयत्यन्तर्हितोऽन्तर्हितश्रयति श्रयत्यन्तर्हितो हिश्चन्तर्हितश्रयति श्रयत्यन्तर्हितो हि अन्तर्हितो हिश्चन्तर्हितोऽन्तर्हितो हि देवलोको देवलोकोऽह्यन्तर्हितोऽन्तर्हितो हि देवलोकः अनन्तर्हित इत्यन्तः
हि देवलोको हि देवलोको मनुष्यलोकान्मनुष्यलोकात् देवलोको हि देवलोको मनुष्यलोकात् देवलोको मनुष्यलोकान्मनुष्यलोकात् देवलोको देवलोको मनुष्यलोकान्न मनुष्यलोकात् देवलोको देवलोको मनुष्यलोकान्न देवलोक इति देवलोकः मनुष्यलोकान्न मनुष्यलोकान्मनुष्यलोकान्नास्मादस्मान्न मनुष्यलोकान्मनुष्यलोकान्नास्माद् मनुष्यलोकादिति मनुष्यलोकात् नास्मादस्मान्नास्माल्लोकाल्लोकादस्मान्नास्माल्लोकात् अस्माल्लोकाल्लोकादस्मादस्माल्लोकात्स्वेदव्यज्ञस्वेदव्यल्लोकादस्मादस्माल्लोकात्स्वेदव्यम् इवेतीति वेवेत्याहुराहुरिति वेवेत्याह इत्याहुराहुरिदेत्याह कः क आहुरिदेत्याह कः आहुः कः क आहुराहुः को हि क आहुराहुः को हि को हि कः को हि तत्तद्धि कः को हि तद् हि तत्तद्भिः तद्वेदवेद तद्भिः तद्वेद तद्वेदवेद तत्तद्वेद यदि यदि वेद तत्तद्वेद यदि वेद यदि यदि वेद वेद यद्यमुष्मिन्नमुष्मिन यदि वेद वेद यद्यमुष्मिन् यद्यमुष्मिन्नमुष्मिन यदि यद्यमुष्मिल्लोके लोके मुष्मिन यदि यद्यमुष्मिल्लोके नमुष्मिल्लोके लोके मुष्मिन्नमुष्मिल्लोकेऽस्त्यस्ति लोके मुष्मिन्नमुष्मिल्लोकेऽस्ति लोकेऽस्त्यस्ति लोके लोकेऽस्ति वावास्ति लोके लोकेऽस्ति वा अस्ति वावास्त्यस्ति वाननवास्त्यस्ति वान वाननवेदीति वाननवेति वेदीति वावेति दिक्षु दिक्षुति वावेति दिक्षु इति दिक्षु दिक्षुदीति दिक्षदीकाशानदीकाशान् दिक्षुदीति दिक्षदीकाशान् दिक्षदीकाशानदीकाशान् दिक्षु दिक्षदीकाशान् करोति करोत्यधीकाशान् दिक्षु दिक्षदीकाशान् करोति अधिकाशान् करोति करोत्यधिकाशानधिकाशान् करोत्यभयोर्भयोः करोत्यधिकाशानधिकाशान् करोत्यभयोः करोत्यभयोर्योः करोति करोत्यभयोर्लोकयोर्लोकयोर्भयोः करोति करोत्यभयोर्लोकयोः अभयोर्लोकयोर्लोकयोर्भयोर्भयोर्लोकयोरभिलित्या अभिलित्यै लोकयोर्भयोर्भयोर्लोकयोरभिलित्यै लोकयोरभिलित्याभिलित्यै लोकयोर्लोकयोरभिलित्यै केशश्मश्रु केशश्मश्रभिलित्यै लोकयोर्लोकयोरभिलित्यै केशश्मश्रु अभिलित्यै केशश्मश्रु केशश्मश्रभिलित्या अभिलित्यै केशश्मश्रुमपदेमपदे केशश्मश्रभिलित्या अभिलित्यै केशश्मश्रुमपदे अभिलित्या इत्यभिलित्यै केशश्मश्रमपदेमपदे केशश्मश्रु केशश्मश्रमपदे नखानि नखानिमपदे केशश्मश्रु केशश्मश्रमपदे नखानि केशश्मश्रुमिति केशश्मश्रु अपदे नखानि नखानिमपदेमपदे नखानि निनि नखानिमपदेमपदे नखानि नि नखानि निनि नखानि नखानि निकृन्दते कृन्दते नि नखानि नखानि निकृन्दते निकृन्दते कृन्दते नि निकृन्दते मृता मृता कृन्दते नि निकृन्दते मृता कृन्दते मृता मृता कृन्दते कृन्दते मृता वै वै मृता कृन्दते कृन्दते मृता वै वै मृता मृता वा एषैषा वै मृता मृता वा एषा वा एषैषा वै वा एषात्वत्वकेषा वै वा एषात्मक एषात्वत्वकेषैषात्मकमेध्या मेध्यात्मकेषैषात्मकमेध्या त्वकमेध्या मेध्यात्वत्वकमेध्या यद्यदमेध्यात्वत्वकमेध्या यद् अमेध्यायद्यदमेध्या मेध्यायत्केशश्मश्रु केशश्मश्रु यदमेध्या मेध्यायत्केशश्मश्रु यत्केशश्मश्रु केशश्मश्रु यद्यत्केशश्मश्रुमृताम् मृताम् केशश्मश्रु यद्यत्केशश्मश्रुमृताम् केशश्मश्रुमृताम् मृताम् केशश्मश्रु केशश्मश्रुमृतामेवैव मृताम् केशश्मश्रु केशश्मश्रुमृतामेव केशश्मश्रुशश्मश्रु मृतामेवैव मृताम् मृतामेव त्वचम् त्वचमेव मृताम् मृतामेव त्वचम्
ఏవత్వజం
अस्नात्यन्तरतोऽन्तरतोऽस्नात्यस्नात्यन्तरत एवैवान्तरतोऽस्नात्यस्नात्यन्तरत एव अन्तरत एवैवान्तरतोऽन्तरत एव मेध्यो मेध्य एवान्तरतोऽन्तरत एव मेध्य एव मेध्यो मेध्य एवैव मेध्यो भवति भवति मेध्य एवैव मेध्यो भवति मेध्यो भवति भवति मेध्यो मेध्यो भवति वाससा वाससा भवति मेध्यो मेध्यो भवति वाससा भवति वाससा वाससा भवति भवति वाससा दीक्षयति दीक्षयति वाससा भवति भवति वाससा दीक्षयति वाससा दीक्षयति दीक्षयति वाससा वाससा दीक्षयति सौम्यं सौम्यं दीक्षयति वाससा वाससा दीक्षयति सौम्यं दीक्षयति सौम्यं सौम्यं दीक्षयति दीक्षयति सौम्यं वै वै सौम्यं दीक्षयति दीक्षयति सौम्यं वै सौम्यं वै वै सौम्यं सौम्यं वै क्षौमं क्षौमं वै सौम्यं सौम्यं वै क्षौमं वै क्षौमं क्षौमं वै वै क्षौमं देवतया देवतया क्षौमं वै वै क्षौमं देवतया क्षौमं देवतया देवतया क्षौमं क्षौमं देवतया सोमगो सोमं देवतया क्षौमं क्षौमं देवतया सोमं देवतया सोमगो सोमं देवतया देवतया सोममेष एष सोमं देवतया देवतया सोममेषः सोममेष एष सोमगो सोममेष देवतान् देवतामेष सोमगो सोममेष देवतान् एष देवतान् देवतामेष एष देवतामुपोप देवतामेष एष देवतामुप देवतामुपोप देवतान् देवतामुपैत्येत्युप देवतान् देवतामुपैति उपैत्येत्युपोपैति यो य एत्युपोपैति यः इति यो य एत्येति यो दीक्षते दीक्षते य एत्येति यो दीक्षते यो दीक्षते दीक्षते यो यो दीक्षते सोमस्य सोमस्य दीक्षते यो यो दीक्षते सोमस्य दीक्षते सोमस्य सोमस्य दीक्षते दीक्षते सोमस्य धनोस्तनोः सोमस्य दीक्षते दीक्षते सोमस्य धनोः सोमस्य धनोस्तनोः सोमस्य सोमस्य धनोरस्य धनोः सोमस्य सोमस्य धनोरसि धनोरस्य धनोस्तनोरसि धनवन् धनवमसि धनोस्तनोरसि धनम् असि धनवन् धनवमस्य धनवम् मे मे धनवमस्य धनवम् मे धनवम् मे मे धनवन् धनवम् मे पाहि पाहि मे धनवन् धनवम् मे पाहि मे पाहि पाहि मे पाहीति पाहि मे पाहीति पाहीति पाहि पाहीत्याहाहेति पाहि पाहीत्याह इत्याहाहेदीत्याह स्वागुस्वामाहेदीत्याह स्वाम् आहस्वागुस्वामाह हस्वामेवैव स्वामाह हस्वामेव स्वामेवैव स्वागुस्वामेव देवतान् देवतामेव स्वागुस्वामेव देवतान् देव देवतान् देवतामेवैव देवतामुपोप देवतामेवैव देवतामुप देवतामुपोप देवतान् देवतामुपैत्येत्युप देवतान् देवतामुपैति उपैत्येत्युपोपैत्यथो अथो एत्युपोपैत्यथो एत्यथो अथो एत्येत्यथो आशिषमाशिषमथो एत्येत्यथो आशिषम् अथो आशिषमाशिषमथो अथो आशिषमेवैवाशिषमथो अथो आशिषमेव अथो इत्यथो आशिषमेवैवाशिषमाशिषमेवैतामेतामेवाशिषमाशिषमेवैताम् आशिषमित्याशिषम् एवैतामेतामेवैवैतामैतामेवैवैतामा एतामैतामेतामाशास्तेषास्त ऐतामेतामाशास्ते आशास्तेषास्त आशास्तेऽग्ने रग्नेशास्त आशास्तेऽग्ने शास्त्रेऽग्ने रग्नेशास्ते शास्त्रेऽग्नेस्तु साधानम् तु साधानमग्नेशास्ते शास्त्रेऽग्नेस्तु साधानम् अग्नेस्तु साधानम् दुषाधानमग्ने रग्नेस्तु साधानम् वायोर्वायोस्तु साधानमग्ने रग्नेस्तु साधानम् वायोः तुषाधानम् वायोर्वायोस्तु साधानम् दुषाधानम् वायोर्वातपानम् वातपानम् वायोस्तु साधानम् दुषाधानम् वायोर्वातपानम् तुषाधानमिति तुषा आधानम् वायोर्वातपानम् वातपानम् वायोर्वायोर्वातपानम् पितृणाम् पितृणाम् वातपानम् वायोर्वायोर्वातपानम् पितृणाम् वातपानम् पितृणाम् पितृणाम् वातपानम् वातपानम् पितृणान् निविर्निविष्पितृणाम् वातपानम् वातपानम् पितृणान् निविः वातपानमिति वातापानम् पितृणान् निविर्निविष्पितृणाम् पितृणान् निविरोषधीनामोषधीनाम् निविपितृणाम् पितृणान् निविरोषधीनाम् निविरोषधीनामोषधीनाम् निविर्निविरोषधीनाम् प्रघातः प्रघात ओषधीनाम् निविर्निविरोषधीनाम् प्रघातः
ఓషధీనాం ప్రఘాత ప్రఘాత ఓషధీనామోషధీనాం ప్రఘాత ఆదిత్యానాం ఆదిత్యానాం ప్రఘాత ఓషధీనామోషధీనాం ప్రఘాత ఆదిత్యానాం ప్రఘాత ఆదిత్యానామాదిత్యానాం ప్రఘాత ప్రఘాత ఆదిత్యానాం ప్రాచీనధాన ప్రాచీనధాన ఆదిత్యానాం ప్రఘాత ప్రఘాత ఆదిత్యానాం ప్రాచీనధాన ప్రఘాత ఇదు ప్రఘాత ఆదిత్యానాం ప్రాచీనధాన ప్రాచీనధాన ఆదిత్యానామాదిత్యానాం ప్రాచీనధాన విశ్వేషాం విశ్వేషాం ప్రాచీనధాన ఆదిత్యానామాదిత్యానాం ప్రాచీనధాన విశ్వేషాం ప్రాచీనకాల విశ్వేషాం విశ్వేషాం ప్రాచీనకాల ప్రాచీనకాల విశ్వేషాం దేవానాం దేవానాం విశ్వేషాం ప్రాచీనకాల ప్రాచీనకాల విశ్వేషాం దేవానాం ప్రాచీనకాన ఇది ప్రాచీనకాన విశ్వేషాం దేవానాం దేవానాం విశ్వేషాం విశ్వేషాం దేవానామోదురోదేవానాం విశ్వేషాం విశ్వేషాం దేవానామోదు దేవానామోదురోదేవానాం దేవానామోదుర్నక్షత్రాణాం నక్షత్రాణామోదుర్దేవానాం దేవానామోదుర్నక్షత్రాణాం ఓదుర్నక్షత్రాణాం నక్షత్రాణామోదురోదుర్నక్షత్రాణామదీకాశాదీకాశా నక్షత్రాణామోదురోదుర్నక్షత్రాణామదీకాశాదీకాశా నక్షత్రాణాం నక్షత్రాణామదీకాశాస్తత్తదీకాశా నక్షత్రాణాం నక్షత్రాణామదీకాశాస్తత్ అధికాశాస్తత్తదీకాశాదీకాశాస్తద్వై వై తదీకాశాదీకాశాస్తద్వై తద్వై వై తత్తద్వా ఏతదేతద్వై తత్తద్వా ఏతదేతద్వై వా ఏతత్ సర్వదేవత్యకం సర్వదేవత్యమేతద్వై వా ఏతత్ సర్వదేవత్యం ఏతత్సర్వదేవత్యకం సర్వదేవత్యమేతదేతత్ సర్వదేవత్యం యద్యత్ సర్వదేవత్యమేతదేతత్ సర్వదేవత్యం యద్ సర్వదేవత్యం యద్యత్ సర్వదేవత్యకం సర్వదేవత్యం యద్వాసో వాసో యత్ సర్వదేవత్యకం సర్వదేవత్యం యద్వాసః సర్వదేవత్యమిది సర్వదేవత్యం యద్వాసో వాసో యద్వాసో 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 యద్ వాసో యద్వాసో వాసో యద్వాససా వాససా యద్వాసో వాసో యద్వాససా యద్వాససా వాససా యద్వాససా దీక్షయతి దీక్షయతి వాససా యద్వాససా దీక్షయతి వాససా దీక్షేతి దీక్షేతి వాససా వాససా దీక్షేతి సర్వాభి సర్వాభిర్దీక్షేతి వాససా వాససా దీక్షేతి సర్వాభి దీక్షేతి సర్వాభి సర్వాభిర్దీక్షేతి దీక్షేతి సర్వాభిరేవైవ సర్వాభిర్దీక్షేతి దీక్షేతి సర్వాభిరేవ సర్వాభిరేవైవ సర్వాభి సర్వాభిరేవైనమేనమేవ సర్వాభి సర్వాభిరేవైనం ఏవైనమేనమేవైవైనం దేవతాభిర్దేవతాభిరేనమేవైవైనం దేవతాభిః ఏనం దేవతాభిర్దేవతాభిరేనమేనం దేవతాభిర్దీక్షైతి దీక్షైతి దేవతాభిరేనమేనం దేవతాభిర్దీక్షైతి దేవతాభిర్దీక్షైతి దీక్షైతి దేవతాభిర్దేవతాభిర్దీక్షైతి బహిప్రాణో బహిప్రాణో దీక్షైతి దేవతాభిర్దేవతాభిర్దీక్షైతి బహిప్రాణ దీక్షైతి బహిప్రాణో బహిప్రాణో దీక్షైతి దీక్షైతి బహిప్రాణో వై వై బహిప్రాణో దీక్షైతి దీక్షైతి బహిప్రాణో వై బహిప్రాణో వై వై బహిప్రాణో బహిప్రాణో వై మనుష్యో మనుష్యో వై బహిప్రాణో బహిప్రాణో వై మనుష్య బహిప్రాణ ఇది బహిర్ప్రాణ వై మనుష్యో మనుష్యో వై వై మనుష్యస్తస్య దస్య మనుష్యో వై వై మనుష్యస్తస్య మనుష్యస్తస్య దస్య మనుష్యో మనుష్యస్తస్యాశనమశనం దస్య మనుష్యో మనుష్యస్తస్యాశనం తస్యాశనమశనం దస్య దస్యాశనం ప్రాణ ప్రాణోశనం దస్య దస్యాశనం ప్రాణ అశలం ప్రాణ ప్రాణోశలమశలం ప్రాణోస్నాత్యష్ణాది ప్రాణోశలమశలం ప్రాణోస్నాది ప్రాణోస్నాత్యష్ణాది ప్రాణ ప్రాణోస్నాది సప్రాణ సప్రాణోష్ణాది ప్రాణ ప్రాణోస్నాది సప్రాణ ప్రాణ ఇది ప్రాణ అష్టాది సప్రాణ సప్రాణోష్ణాత్యష్ణాది సప్రాణ ఏవైవ సప్రాణోష్ణాత్యష్ణాది సప్రాణ ఏవ సప్రాణ ఏవైవ సప్రాణ సప్రాణ ఏవ దీక్షదే దీక్షద ఏవ సప్రాణ సప్రాణ ఏవ దీక్షదే సప్రాణ ఇది సా ప్రాణ ఏవ దీక్షదే దీక్షద ఏవైవ దీక్షద ఆశిద ఆశిదో దీక్షద ఏవైవ దీక్షద ఆశిద దీక్షద ఆశిద ఆశిదో దీక్షదే దీక్షద ఆశిదో భవతి భవత్యాశిదో దీక్షదే దీక్షద ఆశిదో భవతి ఆశిదో భవతి భవత్యాశిద ఆశిదో భవతి యావాన్ భవత్యాశిద ఆశిదో భవతి యావాన్ భవతి యావాన్ యావాన్ భవతి భవతి యావానేవైవ యావాన్ భవతి భవతి యావానేవ యావానేవైవ యావాన్ యావానేవాస్యాస్యైవ యావాన్ యావానేవాస్యేవాస్యాస్యైవైవాస్య ప్రాణ ప్రాణోస్యైవైవాస్య ప్రాణ
अस्य प्राणप्राणो अस्यास्य प्राणस्तेन देन प्राणो अस्यास्य प्राणस्तेन प्राणस्तेन देन प्राणप्राणस्तेन सह सह देन प्राणप्राणस्तेन सह प्राण इति प्राणः तेन सह सह तेन सह मेधम् मेधगो सह तेन सह मेधम् सह मेधम् मेधगो सह सह मेधमुपोप मेधगो सह सह मेधम् मेधमुपोप मेधम् मेधमुपैत्येत्युप मेधम् मेधमुपैति उपैत्येत्युपैति घृतम् घृतमेत्युपैति घृतम् एति घृतम् घृतमेत्येति घृतम् देवानाम् देवानाम् घृतमेत्येति घृतम् देवानाम् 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 घृतम् घृतम् देवानाम् मस्तु मस्तु देवानाम् घृतम् घृतम् देवानाम् मस्तु देवानाम् मस्तु मस्तु देवानाम् देवानाम् मस्तु पितृणाम् पितृणाम् मस्तु देवानाम् देवानाम् मस्तु पितृणाम् मस्तु पितृणाम् पितृणाम् मस्तु मस्तु पितृणाम् निष्पक्वम् निष्पक्वम् पितृणाम् मस्तु मस्तु पितृणाम् निष्पक्वम् पितृणाम् निष्पक्वम् निष्पक्वम् पितृणाम् पितृणाम् निष्पक्वम् मनुष्याणाम् मनुष्याणाम् निष्पक्वम् पितृणाम् पितृणाम् निष्पक्वम् मनुष्याणाम् निष्पक्वम् मनुष्याणाम् मनुष्याणाम् निष्पक्वम् निष्पक्वम् मनुष्याणाम् तत्तम् मनुष्याणाम् निष्पक्वम् निष्पक्वम् मनुष्याणाम् तत् निष्पक्वम् मनुष्याणाम् तत्तम् मनुष्याणाम् मनुष्याणाम् तद्वै वै तन्मनुष्याणाम् मनुष्याणाम् तद्वै तद्वै वै तत्तद्वा एतदेतद्वै तत्तद्वा एतद् वा एतदेतद्वै वा एतत् सर्वदेवत्यगो सर्वदेवत्यमेतद्वै वा एतत् सर्वदेवत्यम् एतत् सर्वदेवत्यगो सर्वदेवत्यमेतदेतत् सर्वदेवत्यम् यद्यत् सर्वदेवत्यमेतदेतत् सर्वदेवत्यम् यद् सर्वदेवत्यम् यद्यत् सर्वदेवत्यगो सर्वदेवत्यम् यन्नवनीतन्नवनीतम् यत् सर्वदेवत्यगो सर्वदेवत्यम् यन्नवनीतम् सर्वदेवत्यमिति सर्वदेवत्यम् यन्नवनीतन्नवनीतम् यद्यन्नवनीतम् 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 यद् नवनीतम् यद्यन्नवनीतन्नवनीतम् यन्नवनीतेन नवनीतेन यन्नवनीतन्नवनीतम् यन्नवनीतेन नवनीतमिति नवनीतम् यन्नवनीतेन नवनीतेन यद्यन्नवनीतेनाभ्यङ्के नवनीतेन यद्यन्नवनीतेनाभ्यङ्के नवनीतेनाभ्यङ्के नवनीतेन नवनीतेनाभ्यङ्के सर्वाः सर्वा अभ्यङ्के नवनीतेन नवनीतेनाभ्यङ्के सर्वाः नवनीतेनेति नवनीतेन अभ्यङ्के सर्वाः सर्वाभ्यङ्केभ्यङ्के सर्वा एवैव सर्वा अभ्यङ्केभ्यङ्के सर्वा एव सर्वाङ्गे सर्वा एवैव सर्वाः सर्वा एव देवता देवता एव सर्वाः सर्वा एव देवताः एव देवता देवता एवैव देवता प्रीणाति प्रीणाति देवता एवैव देवता प्रीणाति देवता प्रीणाति प्रीणाति देवता देवता प्रीणाति प्रच्युतः प्रच्युतः प्रीणाति देवता देवता प्रीणाति प्रच्युतः प्रीणादि प्रच्युतः प्रच्युतः प्रीणादि प्रीणादि प्रच्युतो वै वै प्रच्युतः प्रीणादि प्रीणादि प्रच्युतो वै प्रच्युतो वै वै प्रच्युतः प्रच्युतो वा एष एष वै प्रच्युतः प्रच्युतो वा एषः प्रच्युत इति प्राच्युतः वा एष एष वै वा एषोऽस्मादस्मादेष वै वा एषोऽस्माद् एषोऽस्मादस्मादेष एषोऽस्माल्लोकाल्लोकादस्मादेष एषोऽस्माल्लोकात् अस्माल्लोकाल्लोकादस्मादस्माल्लोकादगतो गतो लोकादस्मादस्माल्लोकादगतः लोकादगतो गतो लोकाल्लोकादगतो देवलोकम् देवलोकमगतो लोकाल्लोकादगतो देवलोकम् अगतो देवलोकम् देवलोकमगतो गतो देवलोकम् यो यो देवलोकमगतो गतो देवलोकम् यः देवलोकम् यो यो देवलोकम् देवलोकम् यो दीक्षितो दीक्षितो यो देवलोकम् देवलोकम् यो दीक्षितः देवलोकमिति देवालोकम् योदीक्षुतो दीक्षुतो यो यो दीक्षुतोऽन्तरान्तरादीक्षितो यो यो दीक्षुतोऽन्तरा दीक्षुतोऽन्तरान्तरादीक्षुतो दीक्षुतोऽन्तरे वेवान्तरादीक्षुतो दीक्षुतोऽन्तरेव अन्तरे वेवान्तरान्तरेव नवनीतम् नवनीतमिवान्तरान्तरेव नवनीतम् इव नवनीतन्नवनीतमिवेव नवनीतम् तस्मात् तस्मान्नवनीतमिवेव नवनीतम् तस्मात् नवनीतम् तस्मात् तस्मान्नवनीतन्नवनीतम् तस्मान्नवनीतेन नवनीतेन तस्मान्नवनीतम् नवनीतम् तस्मान्नवनीतेन
नवनीतमिति नवनीतम् तस्मान्नवनीतेन नवनीतेन तस्मात् तस्मान्नवनीतेनाभ्यभिनवनीतेन तस्मात् तस्मान्नवनीतेनाभि नवनीतेनाभ्यभिनवनीतेन नवनीतेनाभ्यङ्के अङ्केऽभिनवनीतेन नवनीतेनाभ्यङ्के नवनीतेनेति नवनीतेन अभ्यङ्केऽङ्केभ्याभ्यङ्केन वाममनुलाममङ्केभ्याभ्यङ्केन वामम् अङ्केन राममनुलामङ्केऽङ्केन वामम् यदुषा यदुषानुलाममङ्केऽङ्केन वामम् यदुषा अनुलोमम् यदुषा यदुषानुलाममनुलामम् यदुषा व्यावृत्त्यै व्यावृत्ति यदुषानुलाममनुलामम् यदुषा व्यावृत्त्यै अनुलाममित्यनुलामम् यदुषा व्यावृत्त्यै व्यावृत्ति यदुषा यदुषा व्यावृत्त्या इन्द्र इन्द्रो व्यावृत्त्यै यदुषा यदुषा व्यावृत्त्या इन्द्रः व्यावृत्या इन्द्र इन्द्रो व्यावृत्त्यै व्यावृत्या इन्द्रो वृत्रम् वृत्रमिन्द्रो व्यावृत्त्यै व्यावृत्या इन्द्रो वृत्रम् व्यावृत्या इति मे आवृत्त्यै इन्द्रो वृत्रम् वृत्रमिन्द्र इन्द्रो वृत्रमहन्महन् वृत्रमिन्द्र इन्द्रो वृत्रमहन् वृत्रमहन्महन् वृत्रम् वृत्रमहन्तस्य लस्याहन् वृत्रम् वृत्रमहन्तस्य अहन्तस्य लस्याहन्नहन्तस्य कनीनिका कनीनिका तस्याहन्नहन्तस्य कनीनिका तस्य कनीनिका कनीनिका तस्य कनीनिका परापरा कनीनिका तस्य कनीनिका परा कनीनिका परापरा कनीनिका कनीनिका परापतपतत्परा कनीनिका कनीनिका परापतत् परापतपतत्परा परापतत्तदपतत्परा परापतत्तद् अपतत्तत्तदपतदपतत्तदाञ्जनमाञ्जनम् तदपतदपतत्तदाञ्जनम् तदाञ्जनमाञ्जनम् तत्तदाञ्जनमभवद भवदाञ्जनम् तत्तदाञ्जनमभवद् आञ्जनमभवद भवदाञ्जनमाञ्जनमभवद्यद्यद भवदाञ्जनमाञ्जनमभवद्यद् आञ्जनमित्या अञ्जनम् अभवद्यद्यद भवद भवद्यदाङ्क आङ्के यद भवद भवद्यदाङ्के यदाङ्क आङ्के यद्यदाङ्के चक्षुराङ्के यद्यदाङ्के चक्षुः आङ्के चक्षुराङ्क आङ्के चक्षुरेवैव चक्षुराङ्क आङ्के चक्षुरेव चक्षुरङ्कैत्या अङ्के चक्षुरेवैव चक्षश्चक्षुरेव भ्रातृव्यस्य भ्रातृव्यस्यैव चक्षश्चक्षुरेव भ्रातृव्यस्य एव भ्रातृव्यस्य भ्रातृव्यस्यैवैव भ्रातृव्यस्य वृन्दे वृन्दे भ्रातृव्यस्यैवैव भ्रातृव्यस्य वृन्दे भ्रातृव्यस्य वृन्दे वृन्दे भ्रातृव्यस्य भ्रातृव्यस्य वृन्दे दक्षिणम् दक्षिणम् वृन्दे भ्रातृव्यस्य भ्रातृव्यस्य वृन्दे दक्षिणम् वृन्दे दक्षिणम् दक्षिणम् वृन्दे वृन्दे दक्षिणम् पूर्वम् पूर्वम् दक्षिणम् वृन्दे वृन्दे दक्षिणम् पूर्वम् दक्षिणम् पूर्वम् पूर्वम् दक्षिणम् दक्षिणम् पूर्वमा पूर्वम् दक्षिणम् दक्षिणम् पूर्वमा पूर्वमा पूर्वम् पूर्वमाङ्के पूर्वम् पूर्वमाङ्के आङ्के त आङ्के सव्यगो सव्यमङ्क आङ्के सव्यम् अङ्के सव्यगो सव्यमङ्केऽङ्के सव्यगो हि सव्यमङ्केऽङ्के सव्यगो हि सव्यगो हि सव्यगो सव्यगो हि पूर्वम् पूर्वगो हि सव्यगो सव्यगो हि पूर्वम् हि पूर्वम् पूर्वगो हि पूर्वम् मनुष्या मनुष्याः पूर्वगो हि पूर्वम् मनुष्याः पूर्वम् मनुष्या मनुष्याः पूर्वम् पूर्वम् मनुष्या आञ्जद आञ्जदे मनुष्याः पूर्वम् पूर्वम् मनुष्या आञ्जदे मनुष्या आञ्जद आञ्जदे मनुष्या मनुष्या आञ्जदेन नाञ्जदे मनुष्या मनुष्या आञ्जदेन आञ्जदेन नाञ्जद आञ्जदेन आञ्जत आञ्जदेन आञ्जदैत्याञ्जदे ननि ननिधावते धावते निननिधावते निधावते धावते निधावते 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 धावते नीवेव निधावते धावते नीव नीवे वनिनी बहिः वनिनी बहि बहिः वे बहि मनुष्या मनुष्या हि वे बहि मनुष्याः मनुष्या मनुष्या हि मनुष्या धावन्ते धावन्ते मनुष्या हि मनुष्या धावन्ते मनुष्या धावन्ते धावन्ते मनुष्या मनुष्या धावन्ते पञ्च पञ्च धावन्ते मनुष्या मनुष्या धावन्ते पञ्च धावन्ते पञ्च पञ्च धावन्ते धावन्ते पञ्चकर्तः कृत्वः पञ्च धावन्ते धावन्ते पञ्चकर्तः पञ्चकर्तः कृत्वः पञ्च पञ्चकर्तः आकृत्वः पञ्च पञ्चकृत्वः कृत्वा आकृत्वः कृत्व आङ्के आकृत्वः कृत्व आङ्के आङ्केऽङ्क आङ्के पञ्चाक्षरा पञ्चाक्षराङ्क आङ्के पञ्चाक्षरा अङ्के पञ्चाक्षरा पञ्चाक्षराङ्केऽङ्के पञ्चाक्षरा पञ्चपञ्चाक्षराङ्गेऽङ्के पञ्चाक्षरा पङ्गिः पञ्चाक्षरा पञ्चपञ्चपञ्चाक्षरा पञ्चाक्षरा पञ्चपाङ्गः पाङ्गः पञ्चपञ्चाक्षरा पञ्चाक्षरा पञ्चपाङ्गः
ृदासाम्
अमृतदासाम् तासामम्रीतामृतदासाम् यद्यत्तासामम्रीतामृतदासाम् यत् तासाम् यद्यत्तासाम् तासाम् यन्मेध्यम् मेध्यम् यत्तासाम् तासाम् यन्मेध्यम् यन्मेध्यम् मेध्यम् यद्यन्मेध्यम् यज्ञम् यज्ञम् मेध्यम् यद्यन्मेध्यम् यज्ञम् ಮೇಧ್ಯಂಸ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 ೇಧ
ಉದಕ್ರಾಮದಕ್ರಾಮದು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 ದ
क्रामत्क्रामत्ते दग्धाः ते दग्धा दग्धास्ते ते दग्धा अभवन् अभवन् दग्धास्ते ते दग्धा अभवन् दग्धा अभवन् अभवन् दग्धा दग्धा अभवन् यद्यदभवन् दग्धा दग्धा अभवन् यद् अभवन् यद्यदभवन् अभवन् यद्दर्भभुञ्जेलैर्दर्भभुञ्जेलैर्यदभवन्नभवन् यद्दर्भभुञ्जेलैः यद्दर्भभुञ्जेलैर्यद्यद्दर्भभुञ्जेलैर्प्रवैदर्भुञ्जेलैर्प्रवैदिर्भुञ्जेलैर्दर्भभुञ्जेलैर्दर्भभुञ्जेलैर्प्रवैदया याः प्रवैदर्भुञ्जेलैर्दर्भभुञ्जेलैः प्रवैदया
पद्या आत्मात्मावद्याः पद्या आत्मैकविघुंश एकविघुंश आत्मावद्याः पद्या आत्मैकविघुंश आत्मैकविघुंश एकविघुंश आत्मात्मैकविघुंशो यावान् यावानेकविघुंश आत्मात्मैकविघुंशो यावान् एकविघुंशो यावान् यावानेकविघुंश एकविघुंशो यावानेवैव यावानेकविघुंश एकविघुंशो यावानेव एकविघुंश इत्येक विघुंश यावानेवैव यावान् यावानेव पुरुषः पुरुष एव यावान् यावानेव पुरुषः एव पुरुषः पुरुष एवैव पुरुषस्तन्दम् पुरुष एवैव पुरुषस्तम् पुरुषस्तन्दम् पुरुषः पुरुषस्तमपरिवर्गमपरिवर्गन्तम् पुरुषः पुरुषस्तमपरिवर्गम् तमपरिवर्गमपरिवर्गम् तन्तमपरिवर्गम् भवयति भवयत्यपरिवर्गम् तन्तमपरिवर्गम् भवयति अपरिवर्गम् भवयति भवयत्यपरिवर्गमपरिवर्गम् भवयति पञ्चदश्चिन्तनिर्भवयत्यपरिवर्गमपरिवर्गम् भवयति चित्पतिः अपरिवर्गमित्यपरिवर्गम् भवयति चित्पतिश्चित्पतिः पवयति भवेति चित्पतिस्त्वात्त्वा चित्पतिः पवयति भवेति चित्पतिस्त्वा चित्पतिस्त्वात्त्वा चित्पतिश्चित्पतिस्थापनादु पुनादित्वा चित्पतिश्चित्पतिस्थापनादु चित्पतिरिचितोपतिः स्थापनादु पुनादित्वात्त्वा पुनात्विदेति पुनादित्वात्त्वा पुनात्विदि पुनात्विदेति पुनादु पुनात्वित्याह हेति पुनादु पुनात्वित्याह इत्याह हेदीत्याह मनोमन आहेदीत्याह मनः आहमनोमन आहाहमनो वै वै मन आहाहमनो वै मनो वै वै मनोमनो वै चित्पदिश्चित्पदिर्वै मनोमनो वै चित्पतिः वै चित्पदिश्चित्पदिर्वै वै चित्पदिर्मनसा मनसा चित्पदिर्वै वै चित्पदिर्मनसा चित्पदिर्मनसा मनसा चित्पतिश्चित्पदिर्मनसैवैव मनसा चित्पतिश्चित्पदिर्मनसैव चित्पतिरिति चित्पतिः मनसैवैव मनसा मनसैवैनमेनमेव मनसा मनसैवैनम् एवैनमेनमेवैवैनम् पवयति पवयत्येनमेवैवैनम् पवयति एनम् पवयति पवयत्येनमेनम् पवयति वाक्पतिर्वाक्पतिः पवयत्येनमेनम् पवयति वाक्पतिः पवयति वाक्पतिर्वाक्पतिः पवयति पवयति वाक्पतिस्त्वात्त्वा वाक्पतिः पवयति पवयति वाक्पतिस्त्वा वाक्पतिस्त्वात्त्वा वाक्पतिर्वाक्पतिस्थापनादुमनादत्वा वाक्पतिर्वाक्पतिस्थापनादो वाक्पतिर्वाक्पतिः पापनादपनादत्वात्त्वापनात्विदेति पनादत्वात्त्वापनात्विदि पनात्विदेति पनादपनात्वित्याह हेति पनादपनात्वित्याह इत्याह हेदीत्याह वाचा वाचा हेदीत्याह वाचा आह वाचा वाचाहाह वाचैवैव वाचाहाह वाचैव वाचैवैव वाचा वाचैवैनमेनमेव वाचा वाचैवैनम् एवैनमेनमेवैवैनम् भवेति भवेत्येनमेवैवैनम् भवेति एनम् पवयति पवयत्येनमेनम् पवयति देवो देवः पवयत्येनमेनम् पवयति देवः पवयति देवो देवः पवयति पवयति देवस्त्वात्त्वा देवः पवयति पवयति देवस्त्वा देवस्त्वात्त्वा देवो देवस्त्वा सविता सवितात्त्वा देवो देवस्त्वा सविता त्वा सविता सवितात्त्वा सविता पुनातु पुनातु सवितात्त्वा सविता पुनातु सविता पुनात् पुनात् सविता सविता पुनात्विदेति पुनात् सविता सविता पुनात्विदि पुनात्विदेति पुनात् पुनात्त्याह हेति पुनात् पुनात्त्याह इत्याह हेदीत्याह सविधृप्रसोदस्सविधृप्रसोद आहेदीत्याह सविधृप्रसोदः आह सविधृप्रसोदस्सविधृप्रसोद आहाह सविधृप्रसोद एवैव सविधृप्रसोद आहाह सविधृप्रसोद एव सविधृप्रसोद एवैव सविधृप्रसोदस्सविधृप्रसोद एवैनमेनमेव सविधृप्रसोदस्सविधृप्रसोद एवैनम् सवितृप्रसोद इति सवितृप्रसोदः एवैनमेनमेवैवैनम् भवेति भवेत्येनमेवैवैनम् भवेति एनम् भवेति भवेत्येनमेनम् भवेति तस्य तस्य भवेत्येनमेनम् भवेति तस्य भवेति तस्य तस्य भवेति भवेति तस्य देदेतस्य भवेति भवेति तस्य दे तस्य देदेतस्य तस्य दे पवित्रपदे पवित्रपदे चेतस्य तस्य दे पवित्रपदे हे पवित्रपदे पवित्रपदे दे दे पवित्रपदे पवित्रेण पवित्रेण पवित्रपदे दे दे पवित्रपदे पवित्रेण पवित्रपदे पवित्रेण पवित्रेण पवित्रपदे पवित्रपदे पवित्रेण यस्मै यस्मै पवित्रेण पवित्रपदे पवित्रपदे पवित्रेण यस्मै पवित्रपथ इति पवित्रापदे पवित्रेण यस्मै यस्मै पवित्रेण पवित्रेण यस्मैकङ्कं यस्मै पवित्रेण पवित्रेण यस्मैकम् यस्मैकङ्कं यस्मै यस्मैकं पुने पुने कं यस्मै यस्मैकं पुने कं पुने पुने गङ्गं पुने दत्तत्पुने गङ्गं पुने तत् पुने दत्तत्पुने पुने दक्षकेयघोषकेयम् दत्पुने पुने दक्षकेयम् दक्षकेयघोषकेयम् दत्तच्छकेयमिति दक्षकेयम् दत्तच्छकेयमिति
శిషమాశిషమాహేదిత్యాహాశిషం దీక్షిత్తాయేతి దీక్షిత ప్రాయ
సృజా పంచమీం పంచమీకి సృజా సృజా పంచమీం పంచాక్షరా పంచాక్షరా పంచమీకి సృజా సృజా పంచమీం పంచాక్షరా పంచమీం పంచాక్షరా పంచాక్షరా పంచమీం పంచమీం పంచాక్షరా పంచస్ పంచస్ పంచాక్షరా పంచమీం పంచమీం పంచాక్షరా పంచమీ పంచాక్షరాంగ్
ఏవైనా ఏనా ఏవైవైనా లోకాయ లోకాయైనా ఏవైవైనా లోకాయ ఏనా లోకాయ లోకాయైనా ఏనా లోకాయ శ్రమైతి శ్రమైతి లోకాయైనా ఏనా లోకాయ శ్రమైతి లోకాయ శ్రమైతి శ్రమైతి లోకాయ లోకాయ శ్రమైతి తస్మాత్ తస్మాత్ శ్రమైతి లోకాయ లోకాయ శ్రమైతి తస్మాత్ శ్రమైతి తస్మాత్ తస్మాత్ శ్రమైతి శ్రమైతి తస్మాత్ శాంతాః శాంతాస్ తస్మాత్ శ్రమైతి శ్రమైతి తస్మాత్ శాంతాః ృధాత్విదేత వృధాత్ వృధాత్విత్యాహ హేత వృధాత్ వృధాత్విత్యాహ
इत्याह हेदीत्याह यज्ञस्थानम् यज्ञस्थानमाहेदीत्याह यज्ञस्थानम् आह यज्ञस्थानम् यज्ञस्थानमाह यज्ञस्थानमेवैव यज्ञस्थानमाह यज्ञस्थानमेव यज्ञस्थानमेव यज्ञस्थानम् यज्ञस्थानमेव परिपर्येव यज्ञस्थानम् यज्ञस्थानमेव परि यज्ञस्थानमिति यज्ञास्थानम् एव परिपर्येवैव परिवृणक्तिवृणक्तिपर्येवैव परिवृणक्ति परिवृणक्तिवृणक्तिपरिवृणक्तिप्रजापतिप्रजापतिवृणक्तिवृणक्तिप्रजापतिः असृजत सृष्टः परान् सृष्टः पराङ् अयच्छद् ग्रहणस्य यज्ञस्य यज्ञस्य यज्ञस्योद्यत्ये द्वादश द्वादशोद्यत्ये यज्ञस्य यज्ञस्योद्यत्ये द्वादश
द्वादशत्वादशोद्यत्या उद्यत्यै द्वादशवात्सबन्धानि वात्सबन्धानि द्वादशोद्यत्या उद्यत्यै द्वादशवात्सबन्धानि उद्यत्या इत्युदुर्यते द्वादशवात्सबन्धानि वात्सबन्धानि द्वादशत्वादशवात्सबन्धान्युद्वात्सबन्धान्युद्वात्सबन्धानि वात्सबन्धान्युदयच्छन्नयच्छन्नुद्वात्सबन्धानि वात्सबन्धान्युदयच्छन्न वात्सबन्धानीति वात्सबन्धानि उदयच्छन्नयच्छन्नुदुदयच्छन्निदीत्ययच्छन्नुदुदयच्छन्निधि ऐच्छन्नेच्छन्नित्याहुराहरित्ययच्छन्नेच्छन्नित्याहुरित्याहुरित्याहुस्तस्मात्तस्मादाहुरित्याहुस्तस्मात्वादिशभिर्द्वादिशभिस्तस्मादाहुराहुस्तस्मात्वादिशभिः द्वादशभिर्द्वादशभिस्तस्मात्तस्मात्द्वादशभिर्वात्सबन्धविदो वात्सबन्धविदो द्वादशभिस्तस्मात्तस्मात्द्वादशभिर्वात्सबन्धविदो अधीक्षेन्दिरेक्षेन्दिवात्सबन्धविदो अद्वादशभिर्वात्सबन्धविदो अधीक्षेन्दिः द्वादशभिरेक्षेन्दिवात्सबन्धविदो अधीक्षेन्दिवात्सबन्धविदो अधीक्षेन्दिसा वात्सबन्धविदयिति वात्सबन्धाविदः अनष्टग्वाग्वागनष्टगनष्टग्वागनष्टगनष्टग्वागनष्टगनष्टग्वागनष्टगनष्टग्वागनष्टग्वागनष्टग्वागनष्टग्वागनष्टग्वागनष्टग्वागनष्टग्यद्यदनष्टग्वाग्वागनष्टग्यद् एतयच्छच्चैतयैतयच्चादेक्षैतदेक्षयच्चैतयैतयच्चादेक्षयति प्रचादेक्षैतदेक्षयच्चदच्चादेक्षैतवाचा वाचादेक्षयच्चदच्चादेक्षैतवाचा देक्षैतवाचा वाचादेक्षैतदेक्षैतवाचैवैव वाचादेक्षैतदेक्षैतवाचैव वाचैवैव वाचा वाचैवैनमेनमेव वाचा वाचैवैनम् एवैनमेनमेवैवैनगोसर्वया सर्वयैनमेवैवैनगोसर्वया विश्वे देवस्य विश्वे देवस्य विश्वे देवस्य विश्वे देवस्य विश्वे देवस्य देवस्य विश्वे देवस्य देवस्य विश्वे देवस्य विश्वे देवस्य देवस्य विश्वे देवस्य विश्वे देवस्य देवस्य विश्वे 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 देवस्य विश्व
एतेन सावित्री सावित्र्येतेन मर्तः एतेन मर्तो मर्त एतेनैतेन मर्तो वृणीत वृणीत मर्त एतेनैतेन मर्तो वृणीत मर्तो वृणीत वृणीत मर्तो मर्तो वृणीत सख्यगो सख्यम् वृणीत मर्तो मर्तो वृणीत सख्यम् वृणीत सख्यगो सख्यम् वृणीत वृणीत सख्यमिदीत सख्यम् वृणीत वृणीत सख्यमिति सख्यमिदीत सख्यगो सख्यमित्याह हेत सख्यगो सख्यमित्याह ीत्याह पितृदेवत्या पितृदेवत्या हेदीत्याह पितृदेवत्या आह पितृदेवत्या पितृदेवत्याः पितृदेवत्यैतेनैतेन पितृदेवत्याः पितृदेवत्यैतेन पितृदेवत्यैतेनैतेन पितृदेवत्या पितृदेवत्यैतेन विश्वे विश्व एतेन पितृदेवत्या पितृदेवत्यैतेन विश्वे पितृदेवत्येति पितरो देवत्याः एतेन विश्वे विश्व एतेनैतेन विश्वे रायो रायो विश्व एतेनैतेन विश्वे रायः विश्वे रायो रायो विश्वे विश्वे रायै शुध्यसि शुध्यसि रायो विश्वे विश्वे रायै शुध्यसि
रायैषध्यसी शुद्ध्यसि रायो रायैषध्यसीतीति शुद्ध्यसि रायो रायैषध्यसीति शुद्ध्यसीतीति शुद्ध्यसि शुद्ध्यसीत्याह हेति शुद्ध्यसि शुद्ध्यसीत्याह ीत्याह वैश्वदेवी वैश्वदेव्या हेदीत्याह वैश्वदेवी आह वैश्वदेवी वैश्वदेव्याः वैश्वदेव्येतेनैतेन वैश्वदेव्याः वैश्वदेव्येतेन वैश्वदेव्येतेनैतेन वैश्वदेवी वैश्वदेव्येतेन द्युम्नम् द्युम्नमेतेन वैश्वदेवी वैश्वदेव्येतेन द्युम्नम् वैश्वदेवीति वैश्वा देवी एतेन द्युम्नम् द्युम्नमेतेनैतेन द्युम्नम् वृणेत वृणेतद्युम्नमेतेनैतेन द्युम्नम् वृणेत द्युम्नम् वृणेत वृणेतद्युम्नम् द्युम्नम् वृणेत पुष्यसे पुष्यसे वृणेतद्युम्नम् द्युम्नम् वृणेत पुष्यसे वृणेत पुष्यसे पुष्यसे वृणेत वृणेत पुष्यस इति पुष्यसे वृणेत वृणेत पुष्यस इति पुष्यस इति पुष्यसे पुष्यसैत्याह हेति पुष्यसे पुष्यसैत्याह इत्याह हेदीत्याह पौष्णी पौष्ण्या हेदीत्याह पौष्णी आह पौष्णी पौष्ण्याः पौष्ण्येतेनैतेन पौष्ण्याः पौष्ण्येतेन पौष्ण्येतेनैतेन पौष्ण्ये पौष्ण्येतेन सा सैतेन पौष्णी पौष्ण्येतेन सा एतेन सा सैतेनैतेन सा वै वै सैतेनैतेन सा वै वै सा वा एषैषा वै सा वा एषा वा एषैषा वै वा एषर्गृगेषा वै वा एषर्ग एषर्गृगेषैषत् सर्वदेवत्या सर्वदेवत्यर्गेषैषत्सर्वदेवत्या अत्सर्वदेवत्या सर्वदेवत्यर्गृक्सर्वदेवत्या यद्यत्सर्वदेवत्यर्गृक्सर्वदेवत्या यत् सर्वदेवत्या यद्यत्सर्वदेवत्या सर्वदेवत्या यदेतयैतया यत्सर्वदेवत्या सर्वदेवत्या यदेतया सर्वदेवत्येति सर्वा देवत्याः यदेतयैतया यद्यदेतयच्चैतया यद्यदेतयच्चैतयैतयच्चादेक्षैरदेक्षयत्युचैतयैतयच्चादेक्षयति अचादेक्षैरदेक्षयत्युचत्यादेक्षैरसर्वाभिः सर्वाभिर्देक्षयत्युचत्यादेक्षैरसर्वाभिः सर्वाभिर्देक्षैरदेक्षैरसर्वाभिरेवैव सर्वाभिर्देक्षैरदेक्षैरसर्वाभिरेव सर्वाभिरेवैव सर्वाभिः सर्वाभिरेवैनमेनमेव सर्वाभिः सर्वाभिरेवैनम् एवैनमेनमेवैवैनम् देवताभिर्देवताभिरेनमेवैवैनम् देवताभिः एनम् देवताभिर्देवताभिरेनमेनम् देवताभिर्देक्षैर्देक्षैर्देवताभिरेनमेनम् देवताभिर्देक्षैः देवताभिर्देक्षैर्देक्षैर्देवताभिर्देवताभिर्देक्षैर्सप्ताक्षरम् सप्ताक्षरम् देक्षैर्देवताभिर्देवताभिर्देक्षैर्सप्ताक्षरम् देक्षैत सप्ताक्षरगो सप्ताक्षरम् देक्षैत देक्षैत सप्ताक्षरम् प्रथमम् प्रथमगो सप्ताक्षरम् देक्षैत देक्षैत सप्ताक्षरम् प्रथमम् सप्ताक्षरम् प्रथमम् प्रथमगो सप्ताक्षरगो सप्ताक्षरम् प्रथमम् पदम् पदम् प्रथमगो सप्ताक्षरगो सप्ताक्षरम् प्रथमम् पदम् सप्ताक्षरमिति सप्ताक्षरम् प्रथमम् पदम् पदम् प्रथमम् प्रथमम् पदमष्टाक्षराण्यष्टाक्षराणि पदम् प्रथमम् प्रथमम् पदमष्टाक्षराणि पदमष्टाक्षराण्यष्टाक्षराणि पदम् पदमष्टाक्षराणि त्रीणि त्रीण्यष्टाक्षराणि पदम् पदमष्टाक्षराणि त्रीणि अष्टाक्षराणि त्रीणि त्रीण्यष्टाक्षराण्यष्टाक्षराणि त्रीणि यानि यानि त्रीण्यष्टाक्षराण्यष्टाक्षराणि त्रीणि यानि अष्टाक्षराणीत्यष्टाक्षराणि त्रीणि यानि यानि त्रीणि त्रीणि यानि त्रीणि त्रीणि यानि त्रीणि त्रीणि यानि त्रीणि यानि त्रीणि त्रीणि यानि यानि त्रीणि तानि तानि त्रीणि यानि यानि त्रीणि तानि त्रीणि तानि तानि त्रीणि त्रीणि तान्यष्टावष्टौ तानि त्रीणि त्रीणि तान्यष्टौ तान्यष्टावष्टौ तानि तान्यष्टावुपोभाष्टौ तानि तान्यष्टावुप अष्टावुपोपाष्टावष्टावुप इन्दि यञ्जुपाष्टावष्टावुप इन्दि उपयन्दि यञ्जुपोपयन्दि यानि यानि यञ्जुपोपयन्दि यानि यन्दियानि यानि यन्दियन्ति यानि चत्वारि चत्वारि यानि यन्दियन्ति यानि चत्वारि यानि चत्वारि चत्वारि यानि यानि चत्वारि तानि तानि चत्वारि यानि यानि चत्वारि तानि चत्वारि तानि तानि चत्वारि चत्वारि तान्यष्टावष्टौ तानि चत्वारि चत्वारि तान्यष्टौ तान्यष्टावष्टौ तानि तान्यष्टौ यद्यदष्टौ तानि तान्यष्टौ यद् अष्टौ यद्यदष्टावष्टौ यदष्टाक्षराष्टाक्षरा यदष्टावष्टौ यदष्टाक्षरा यदष्टाक्षराष्टाक्षरा यद्यदष्टाक्षरा तेन देनाष्टाक्षरा यद्यदष्टाक्षरा तेन
అష్టాక్షరాతేన తేనాష్టాక్షరాష్టాక్షరాతేన గాయత్రీ గాయత్రీ తేనాష్టాక్షరాష్టాక్షరాతేన గాయత్రీ అష్టాక్షరేత్యష్టాక్షరాతేన గాయత్రీ గాయత్రీ తేన గాయత్రీ యద్యద్గాయత్రీ తేన గాయత్రీ యత్ గాయత్రీ యద్యద్గాయత్రీ గాయత్రీ యదేకాదశాక్షరైకాదశాక్షరాయద్గాయత్రీ గాయత్రీ యదేకాదశాక్షరా ఏకాదశాక్షరైకాదశాక్షరా యజ్జలేకాదశాక్షరా తేనైకాదశాక్షరా యజ్జలేకాదశాక్షరా తేన ఏకాదశాక్షరా తేనైకాదశాక్షరైకాదశాక్షరా తేన తృష్టకృష్టకాదశాక్షరైకాదశాక్షరా తేన తృష్టక ఏకాదశాక్షరేత్యేకాదశాక్షరా తేన తృష్టకృష్టక్తేన తృష్టజ్ఞతేన తృష్టజ్ఞ ద్వాదశాక్షరాద్వాదశాక్షరాయత్రిష్టక్తిష్టక్తిద్వాదశాక్షరా తేన జగతి జగతి తేన తేన జగతి సా జగతి తేన తేన జగతి సా జగతి సా జగతి జగతి సా వై వై సా జగతి జగతి సా వై వై సా వా ఏషా వై సా వా ఏషా వా ఏషా వై వా ఏషర్గ్రగేషా వై వా ఏషర్గ ఏషర్గ్రగేషక్ సర్వాణి సర్వాణ్యేషక్ సర్వాణి సర్వాణి సర్వాణ్యర్గత్ సర్వాణి ఛందాగుంసి ఛందాగుంసి సర్వాణ్యర్గత్ సర్వాణి ఛందాగుంసి సర్వాణి ఛందాగుంసి ఛందాగుంసి సర్వాణి సర్వాణి ఛందాగుంసి యద్యచ్ఛందాగుంసి సర్వాణి సర్వాణి ఛందాగుంసి ఛందాగుంసి యద్యచ్ఛందాగుంసి ఛందాగుంసి యదేతయైతయాయచ్ఛందాగుంసి ఛందాగుంసి యదేతయాయతయాయ్యదేతయచ్చైతయాయ్యదేతయచ్చ ఏదేక్షేదేక్షేచ్చుచైతయైతయచ్చాదేక్షేదేక్షేచ్చుచైతయైతయచ్చాదేక్షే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 దేక్ష
छन्दाभिः एनम् छन्दाभिश्छन्दाभिरेनमेनम् छन्दाभिर्दीक्षैति दीक्षैति छन्दाभिरेनमेनम् छन्दाभिर्दीक्षैति छन्दाभिर्दीक्षैति दीक्षैति छन्दाभिश्छन्दाभिर्दीक्षैति सप्ताक्षरगुण सप्ताक्षरम् दीक्षैति छन्दाभिश्छन्दाभिर्दीक्षैति सप्ताक्षरम् छन्दाभिरिति छन्दाभिः दीक्षैति सप्ताक्षरगो सप्ताक्षरम् दीक्षैति दीक्षैति सप्ताक्षरम् प्रथमम् प्रथमगो सप्ताक्षरम् दीक्षैति दीक्षैति सप्ताक्षरम् प्रथमम् सप्ताक्षरम् प्रथमम् प्रथमगो सप्ताक्षरगो सप्ताक्षरम् प्रथमम् पदम् पदम् प्रथमगो सप्ताक्षरगो सप्ताक्षरम् प्रथमम् पदम् सप्ताक्षरमिति सप्ताक्षरम् प्रथमम् पदम् पदम् प्रथमम् प्रथमम् पदगो सप्तपदा सप्तपदा पदम् प्रथमम् प्रथमम् पदगो सप्तपदा पदगो सप्तपदा सप्तपदा पदम् पदगो सप्तपदा शिक्वरि शिक्वरि सप्तपदा पदम् पदगो सप्तपदा शिक्वरि सप्तपदा शिक्वरि शिक्वरि सप्तपदा सप्तपदा शिक्वरि पशुः पशुः शिक्वरि सप्तपदा सप्तपदा शिक्वरि पशुः सप्तपदेति सप्तापदा शिक्वरि पशुः पशुः शिक्वरि शिक्वरि पशुः शिक्वरि शिक्वरि पशुः शिक्वरि शिक्वरि पशुः शिक्वरि पशवश्चक्वरी शिक्वरी पशवः पशवश्चक्वरी पशून् पशून् शक्वरी पशवः पशवश्चक्वरी पशून् शक्वरी पशून् पशून् शक्वरी शक्वरी पशोनेवैव पशून् शक्वरी शक्वरी पशोनेव पशोनेवैव पशून् पशोनेवावैव पशून् पशोनेवाव एवावैवैवावरुन्धे रुन्धे वैवैवावरुन्धे अवरुन्धे रुन्धे वावरुन्ध एकस्मादेकस्माद् रुन्धे वावरुन्ध एकस्माद् रुन्ध एकस्मादेकस्माद् रुन्धे रुन्ध एकस्मादक्षरादक्षरादेकस्माद् रुन्धे रुन्ध एकस्मादक्षराद् एकस्मादक्षरादक्षरादेकस्मादेकस्मादक्षरादराप्तमनाप्तमक्षरादेकस्मादेकस्मादक्षरादराप्तम् अक्षरादनाप्तमनाप्तमक्षरादक्षरादनाप्तम् प्रथमम् प्रथममनाप्तमक्षरादक्षरादनाप्तम् प्रथमम् अनाप्तम् प्रथमम् प्रथममनाप्तमनाप्तम् प्रथमम् पदम् पदम् प्रथममनाप्तमनाप्तम् प्रथमम् पदम् प्रथमम् पदम् पदम् प्रथमम् प्रथमम् वदन्तस्मात् तस्मात् पदम् प्रथमम् प्रथमम् वदन्तस्मात्
పదంతస్మాత్ తస్మాత్ పదం వదంతస్మాద్యద్యత్ తస్మాత్ పదం వదంతస్మాద్యదం తస్మాద్యద్యత్ తస్మాత్ తస్మాద్యద్రాజో వాజో యత్తస్మాత్ తస్మాద్యద్రాజః యద్రాజో వాజో యద్యద్రాజో నాప్తమనాప్తం వాజో యద్యద్రాజో నాప్తం రాజో నాప్తమనాప్తం వాజో వాజో నాప్తం దక్కదనాప్తం వాజో వాజో నాప్తం దద్ అనాప్తం దక్కదనాప్తమనాప్తం దన్ మనుష్యా మనుష్యాస్తదనాప్తమనాప్తం దన్ మనుష్యాః మనుష్యా ఉప మనుష్యా ఉప మనుష్యా ఉప జీవంతి పూర్ణయా జీవంతి పూర్ణయా జ్యోతి పూర్ణయా జీవంతి పూర్ణయా జ్యోతి అధిష్టమానే ఇత్యధిష్టమానే కృష్ణ రూపకో రూపం కృష్ణ కృష్ణ రూపం కృత్వా కృత్వా రూపం కృష్ణ కృష్ణ రూపం కృత్వా రూపం కృత్వా కృత్వా రూపం కృష్ణ కృష్ణ రూపం కృత్వా అధిష్టమానే ఇత్యధిష్టమానే కృష్ణ రూపకో రూపం కృత్వా విక్రమ్యా విక్రమ్య కృత్వా రూపం కృత్వా విక్రమ్యా అధిష్టదామధిష్టదామ విక్రమ్య కృత్వా కృత్వా విక్రమ్యా అధిష్టదాం అవక్రమ్యాధిష్టదామధిష్టదామ విక్రమ్య విక్రమ్యాధిష్టదాం దేదే అధిష్టదామ విక్రమ్యా విక్రమ్యాధిష్టదాం అవక్రమ
అమన్యంతయ్యమన్యంతావన్యంతయం వై వై యమన్యంతావన్యంతయం వై యం వై వైయం వా ఇమే ఇమే వైయం వా ఇమే వా ఇమే ఇమే వై వా ఇమే ఉపావత్సద ఉపావత్సద ఇమే వై వా ఇమే ఉపావత్సద ఇమే ఉపావత్సద ఉపావత్సద ఇమే ఇమే ఉపావత్సద సహ ఉపావత్సద ఇమే ఇమే ఉపావత్సద సహ ఇమే ఇమే ఉపావత్సద స ఉపావత్సద ఉపావత్సద ఇదమిదగం స ఉపావత్సద ఉపావత్సద ఇదం ఉపావత్సద ఇత్యుపావత్సద స ఇదమిదగోంస ఇదం భవిష్యతి భవిష్యతి ఇదగోంస ఇదం భవిష్యతి ఇదం భవిష్యతి భవిష్యదేదమిదం భవిష్యతీతి భవిష్యదేదమిదం భవిష్యతీతి భవిష్యతీతి భవిష్యతి భవిష్యతీతి తేతే ఇది భవిష్యతి భవిష్యతీతి తే ఇది తేతే ఇదీతి తే ఉపోపతే ఇదీతి తే ఉప తే ఉపోపతే తే ఉపామంత్రయంతామంత్రయంతోపతే తే ఉపామంత్రయంత తే ఇది తే ఉపామంత్రయంతామంత్రయంతోపోపామంత్రయంతే తే అమంత్రయంతోపోపామంత్రయంతే అమంత్రయంతే తే అమంత్రయంతామంత్రయంతే అహోరాత్రయోరహోరాత్రయోస్తే అమన్యంతామన్యంతే అహోరాత్రయో అహోరాత్రయోరహోరాత్రయోస్తే తే అహోరాత్రయోర్మహిమానం మహిమానం అహోరాత్రయోస్తే తే అహోరాత్రయోర్మహిమానం తే ఇది తే అహోరాత్రయోర్మహిమానం మహిమానం అహోరాత్రయోరహోరాత్రయోర్మహిమానమపనిధాయ పనిధాయ మహిమానం అహోరాత్రయోరహోరాత్రయోర్మహిమానమపనిధాయ అహోరాత్రయోరిత్య మహిమానమపనిధాయ పనిధాయ మహిమానం మహిమానమపనిధాయ దేవాన్ దేవానపనిధాయ మహిమానం మహిమానమపనిధాయ దేవాన్ అపనిధాయ దేవాన్ దేవానపనిధాయ పనిధాయ దేవానుపావత్తేదానుపావత్తేదానుపనిధాయపనిధాయ దేవానుపావత్తేదాం అపనిధాయేత్యపనిధాయ దేవానుపావత్తేదాముపావత్తేదాన్ దేవాన్ దేవానుపావత్తేదామేష ఏష ఉపావత్తేదాన్ దేవాన్ దేవానుపావత్తేదామేష ఉపావత్తేదామేష ఏష ఉపావత్తేదాముపావత్తేదామేష వై వా ఏష ఉపావత్తేదాముపావత్తేదామేష వై ఉపావత్తేదామిత్యుపావర్తేతాం ఏష వై వా ఏష ఏష వా అచ్చో వా ఏష వా అచ వా అచ అచో వై వా అచో వర్ణో వర్ణ అచో వై వా అచో వర్ణ అచో వర్ణో వర్ణ అచ అచో వర్ణో యద్యద్వర్ణ అచ అచో వర్ణో యద్ వర్ణో యద్వర్ణో వర్ణో యక్రగో శుక్లం యద్వర్ణో వర్ణో యక్రం యక్రగో శుక్లం యద్క్రం కృష్ణాజనస్ కృష్ణాజనస్ శుక్లం యద్క్రం కృష్ణాజనస్ శుక్లం కృష్ణాజనస్ కృష్ణాజనస్ శుక్లగో శుక్లం కృష్ణాజనస్ ఏష కృష్ణాజనస్ శుక్లగో శుక్లం కృష్ణాజనస్ కృష్ణాజనస్ ఏష కృష్ణాజనస్ కృష్ణాజనస్ సాంన సాంన ఏష కృష్ణాజనస్ కృష్ణాజనస్ సాంన కృష్ణాజనస్యేతి కృష్ణాజనస్య ఏష సాంన సాంన ఏష ఏష సాంనో యద్యత్ సాంన ఏష ఏష సాంనో యద్ సాంనో యద్యత్ సాంన సాంనో యత్ కృష్ణం కృష్ణం యత్ సాంన సాంనో యత్ కృష్ణం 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 యద్యత్ కృష్ణమృత్ సామయో సామయో కృష్ణం యద్యత్ కృష్ణమృత్ సామయో కృష్ణమృత్ సామయోరుత్ సామయో కృష్ణం కృష్ణమృత్ సామయో శిల్పే శిల్పే రుత్ సామయో కృష్ణం కృష్ణమృత్ సామయో శిల్పే రుత్ సామయో శిల్పే శిల్పే రుత్ సామయోరుత్ సామయో శిల్పే స్థస్థ శిల్పే రుత్ సామయోరుత్ సామయో శిల్పే స్థ రుత్ సామయోరుత్యుర్గోత్ సామయో శిల్పే స్థస్థ శిల్పే శిల్పే స్థైది స్థ శిల్పే శిల్పే స్థైది శిల్పే ఇది శిల్పే స్థైతేస్థైత్యాహేదిస్థైత్యాహేదీత్యాహక్సామే అక్సామే ఆహేదీత్యాహక్సామే ఆహక్సామే అక్సామే ఆహాహక్సామే ఏవైవక్సామే ఆహాహక్సామే ఏవ అక్సామే ఏవైవక్సామే అక్సామే ఏవ వా వైవక్సామే అక్సామే ఏవ వా అక్సామే ఇత్యర్గోక్సామే ఏవా వా వై వై వావరుంధే రుంధే వై వై వావరుంధే అవరుంధే రుంధే వావరుంధ ఏష ఏష రుంధే వావరుంధ ఏష రుంధ ఏష ఏష రుంధే రుంధ ఏష వై వా ఏష రుంధే రుంధ ఏష వై ఏష వై వా ఏష ఏష వా అన్నోన్నో వా ఏష ఏష వా అన్న వా అన్నోన్నో వై వా అన్నో వర్ణో వర్ణోన్నో వై వా అన్నో వర్ణ
अह्नो वर्णो वर्णोऽह्नोऽह्नो वर्णो यद्यद्वर्णोऽह्नोऽह्नो वर्णो यत् वर्णो यद्यद्वर्णो वर्णो यच्छुक्लगो शुक्लम् यद्वर्णो वर्णो यच्छुक्लम् यच्छुक्लगो शुक्लम् यद्यच्छुक्लम् कृष्णाजनस्य कृष्णाजनस्य शुक्लम् यद्यच्छुक्लम् कृष्णाजनस्य शुक्लम् कृष्णाजनस्य कृष्णाजनस्य शुक्लगो शुक्लम् कृष्णाजनस्यैष एष कृष्णाजनस्य शुक्लगो शुक्लम् कृष्णाजनस्यैष कृष्णाजनस्यैष एष कृष्णाजनस्य कृष्णाजनस्यैष रात्रिया रात्रिया एष कृष्णाजनस्य कृष्णाजनस्यैष रात्रिया कृष्णाजनस्येत् कृष्णाजनस्य एष रात्रिया रात्रिया एष रात्रिया यद्यद्रात्रिया एष रात्रिया यद् रात्रिया यद्यद्रात्रिया रात्रिया यत्कृष्णम् कृष्णम् यद्रात्रिया रात्रिया यत्कृष्णम् यत्कृष्णम् कृष्णम् यद्यत्कृष्णम् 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 यद् कृष्णम् यद्यत्कृष्णम् कृष्णम् यदेवैव यत्कृष्णम् कृष्णम् यदेव यदेवैव यद्यदेवेन योरेण यो रेव यद्यदेवेन योः एवैन यो रेण यो देवैवेन योस्तत्र तत्रैन यो देवैवेन योस्तत्र येन योस्तत्र तत्रैन योरेण योस्तत्रन्यक्तन्यक्तम् तत्रैन योरेण योस्तत्रन्यक्तम् तत्रन्यक्तन्यक्तम् तत्र तत्रन्यक्तम् दत्तन्यक्तम् तत्र तत्रन्यक्तम् तद् न्यक्तम् दत्तन्यक्तन्यक्तम् तदेवैव तन्यक्तन्यक्तम् तदेव यत्तमिति अक्तम् तदेवैव दत्तदेव वैव दत्तदेव वृन्दे वावृन्दे कृष्णाजनेन कृष्णाजनेन वृन्दे वावृन्दे कृष्णाजनेन वृन्दे कृष्णाजनेन कृष्णाजनेन वृन्दे वृन्दे कृष्णाजनेन दीक्षयति दीक्षयति कृष्णाजनेन वृन्दे वृन्दे कृष्णाजनेन दीक्षयति कृष्णाजनेन दीक्षयति दीक्षयति कृष्णाजनेन कृष्णाजनेन दीक्षयति ब्रह्मणो ब्रह्मणो दीक्षयति कृष्णाजनेन कृष्णाजनेन दीक्षयति ब्रह्मणः कृष्णाजनेनेति कृष्णाजनेन दीक्षयति ब्रह्मणो ब्रह्मणो दीक्षयति दीक्षयति ब्रह्मणो वै ब्रह्मणो दीक्षयति दीक्षयति ब्रह्मणो वै ब्रह्मणो ब्रह्मणो वा एतदेतद्वै ब्रह्मणो ब्रह्मणो वा एतद् वा एतदेतद्वै वा एतद्रूपको रूपमेतद्वै वा एतद्रूपम् एतद्रूपको रूपमेतदेतद्रूपम् यद्यद्रूपमेतदेतद्रूपम् यद् रूपम् यद्यद्रूपको रूपम् यत्कृष्णाजनम् कृष्णाजनम् यद्रूपको रूपम् यत्कृष्णाजनम् यत्कृष्णाजनम् कृष्णाजनम् यद्यत्कृष्णाजनम् ब्रह्मणा ब्रह्मणा कृष्णाजनम् यद्यत्कृष्णाजनम् ब्रह्मणा कृष्णाजनम् ब्रह्मणा ब्रह्मणा कृष्णाजनम् कृष्णाजनम् ब्रह्मणैवैव ब्रह्मणा कृष्णाजनम् कृष्णाजनम् ब्रह्मणैव कृष्णाजनमिति कृष्णाजनम् ब्रह्मणैवैव ब्रह्मणा ब्रह्मणैवैनमेनमेव ब्रह्मणा ब्रह्मणैवैनम् एवैनमेनमेवैवैनम् दीक्षयति दीक्षयत्येनमेवैवैनम् दीक्षयति एनम् दीक्षयति दीक्षयत्येनमेनम् दीक्षयतीमामिमाम् दीक्षयत्येनमेनम् दीक्षयतीमाम् दीक्षयतीमामिमाम् दीक्षयति दीक्षयतीमाम् धियम् धीमिमाम् दीक्षयति दीक्षयतीमाम् धियम् इमाम् धियम् धीमिमामिमाम् धियको शिक्षमाणस्य शिक्षमाणस्य धीमिमामिमाम् धियको शिक्षमाणस्य शिक्षमाणस्य धियम् धीमो शिक्षमाणस्य देवदेव शिक्षमाणस्य धियम् धीमो शिक्षमाणस्य देव शिक्षमाणस्य देवदेव शिक्षमाणस्य शिक्षमाणस्य देवेदीति देव शिक्षमाणस्य शिक्षमाणस्य देवेदि देवेदीति देवदेवेत्याह हेति देवदेवेत्याह इत्याह हेदीत्याह यथा युर्यथा युरा हेदीत्याह यथा युः आह यथा युर्यथा युराह हयथा युरेवैव यथा युराह हयथा युरेव यथा युजदेवैव यथा युजर्यथा युजदेवैतदेतदेव यथा युजर्यथा युजदेवैतद् यथा युजर्ति यथा युजुः एवैतदेतदेवैवैदद्यर्भोगर्भ एतदेवैवैदद्यर्भः एतद्यर्भोगर्भ एतदेतद्यर्भो वै गर्भ एतदेतद्यर्भो वै गर्भो वै गर्भो गर्भो वा एष वै गर्भो गर्भो वा एषः वा एष वै वा एष यद्यदेश वै वा एष यद् एष यद्यदेश एष यद्दीक्षितो दीक्षितो यदेश एष यद्दीक्षितः यद्दीक्षितो दीक्षितो यद्यद्दीक्षिण उल्बमुल्बम् दीक्षितो यद्यद्दीक्षिण उल्बम् दीक्षिण उल्बमुल्बम् दीक्षितो दीक्षिण उल्बम् वास वास उल्बम् दीक्षितो दीक्षिण उल्बम् वास उल्बम् वास वास उल्बमुल्बम् वास प्रप्रवास उल्बमुल्बम् वास प्र वास प्रप्रवास वास प्रोर्णुद ऊर्णुदे प्रवासो वास प्रोर्णुदे प्रोर्णुद ऊर्णुदे प्रप्रोर्णुदे तस्मात् तस्मादूर्णुदे प्रप्रोर्णुदे तस्मात्
ఊర్ణతే తస్మాత్ తస్మాదూర్ణత ఊర్ణతే తస్మాద్గర్భాగర్భాస్తస్మాదూర్ణత ఊర్ణతే తస్మాద్గర్భాగర్భాస్తస్మాత్తస్మాద్గర్భా ప్రావృతా ప్రావృతాగర్భాస్తస్మాత్తస్మాద్గర్భా ప్రావృతా గర్భా ప్రావృతా జాయంతే తదంగిరసోంగిరసస్తత్తరంగిరసస్సు వర్గగోసు వర్గమంగిరసస్తత్తరంగిరసస్సు వర్గం
అంగరసస్వర్గోసవర్గమంగరసోంగరసస్వర్గం లోకం లోకకోసవర్గమంగరసోంగరసస్వర్గం లోకం స్వర్గం లోకం లోకకోసవర్గకోసవర్గం లోకయంతో లోకకోసవర్గకోసవర్గం లోకయంత స్వర్గమితి సువహాగం లోకయంతోయంతో లోకం లోకయంత ఊర్జమోర్జయంతో లోకం లోకయంత ఊర్జం ఎంతోర్జమోర్జయంతోయంత ఊర్జం విభ్యోర్జయంతోయంత ఊర్జం వి ఊర్జం విభ్యోర్జమోర్జం వ్యభజంత భజంత వ్యోర్జమోర్జం వ్యభజంత వ్యభజంత భజంత వివ్యభజంత తతస్తో భజంత వివ్యభజంత తత అభజంత తతస్తో భజంత భజంత తతో యత్తతో భజంత భజంత తతో యత్ అభవన్నభవన్ శరా అభవన్ అభవన్ శరా శరా అభవన్నోర్గోర్గ భవన్ శరా శరా అభవన్నోర్ అభవన్నోర్గోర్గ భవన్ అభవన్నోర్గ్వై వా ఓర్గ భవన్ అభవన్నోర్గ్వై ఓర్గ్వై వా ఓర్గోర్గ్వై శరా శరా వా ఓర్గోర్గ్వై శరా వై శరా శరా వై వై శరా యజ్జత్ శరా వై వై శరా యత్ శరా యజ్జత్ శరా శరా యచ్చరమయి శరమయి యచ్చరా శరా యచ్చరమయి యచ్చరమయి శరమయి యజ్జరమయి మేఖలా మేఖలా శరమయి యజ్జరమయి మేఖలా శరమయి మేఖలా మేఖలా శరమయి శరమయి మేఖలా భవతి భవతి మేఖలా శరమయి శరమయి మేఖలా భవతి శరమయీతి శరామయీ మేఖలా భవతి భవతి మేఖలా మేఖలా భవత్యోర్జమోర్జం భవతి మేఖలా మేఖలా భవత్యోర్జం భవత్యోర్జమోర్జం భవతి భవత్యోర్జమేవైవోర్జం భవతి భవత్యోర్జమేవ ఊర్జమేవైవోర్జమోర్జమేవావైవోర్జమోర్జమేవావైవైవావరుంధేరుంధేరుంధేవైవైవావరుంధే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 రుంధ
मध्यतः नह्यति मध्यतो मध्यतो नह्यति नह्यति मध्यत एवैव मध्यतो नह्यति नह्यति मध्यत एव मध्यत एवैव मध्यतो मध्यत एवास्मास्मा एव मध्यतो मध्यत एवास्मै एवास्मास्मा एवैवास्मा ऊर्जमूर्जमस्मा एवैवास्मा ऊर्जम् अस्मा ऊर्जमूर्जमस्मास्मा ऊर्जम् दधाति दधात्योर्जमस्मास्मा ऊर्जम् दधाति ऊर्जम् दधाति दधात्योर्जमूर्जम् दधाति तस्माद्दधात्योर्जमूर्जम् दधाति तस्मात् दधातिरस्मात्तस्माद्दधाति दधाति तस्मान्मध्यतो मध्यतस्तस्माद्दधाति दधाति तस्मान्मध्यतस्मान्मध्यत ऊर्जोर्जामध्यतस्तस्मात्तस्मान्मध्यत ऊर्जा मध्यत ऊर्जोर्जा मध्यतो मध्यत ऊर्जा भुञ्जते भुञ्जत ऊर्जा मध्यतो मध्यत ऊर्जा भुञ्जते ऊर्जा भुञ्जते भुञ्जत ऊर्जोर्जा भुञ्जत ऊर्ध्वमूर्ध्वम् भुञ्जत ऊर्जोर्जा भुञ्जत ऊर्ध्वम् भुञ्जत ऊर्ध्वमूर्ध्वम् भुञ्जते भुञ्जत ऊर्ध्वम् वै वा ऊर्ध्वम् भुञ्जते भुञ्जत ऊर्ध्वम् वै ऊर्ध्वम् वै वा ऊर्ध्वमूर्ध्वम् वै पुरुषस्य पुरुषस्य वा ऊर्ध्वमूर्ध्वम् वै पुरुषस्य वै पुरुषस्य पुरुषस्य वै वै पुरुषस्य नाभ्येनाभ्ये पुरुषस्य वै वै पुरुषस्य नाभ्यैः पुरुषस्य नाभ्येनाभ्ये पुरुषस्य पुरुषस्य नाभ्ये मेध्यम् मेध्यन्नाभ्ये पुरुषस्य पुरुषस्य नाभ्ये मेध्यम् नाभ्ये मेध्यम् मेध्यन्नाभ्येनाभ्ये मेध्यमवाचेनमवाचेनम् मेध्यन्नाभ्येनाभ्ये मेध्यमवाचेनम् मेध्यमवाचेनमवाचेनम् मेध्यम् मेध्यमवाचेनम मेध्यम मेध्यमवाचेनम् मेध्यम् मेध्यमवाचेनम मेध्यम् अवाचेनम मेध्यम मेध्यमवाचेनम वाचेनम मेध्यम् यद्यत मेध्यमवाचेनम वाचेनम मेध्यम् यत् अमेध्यम् यद्यत मेध्यम मेध्यम् यन्मध्यतो मध्यतो यद मेध्यम मेध्यम् यन्मध्यतः यन्मध्यतो मध्यतो यद्यन्मध्यतः सन्नह्यति सन्नह्यति मध्यतो यद्यन्मध्यतः सन्नह्यति मध्यतः सन्नह्यति सन्नह्यति मध्यतो मध्यतः सन्नह्यति मेध्यम् मेध्यमो सन्नह्यति मध्यतो मध्यतः सन्नह्यति मेध्यम्
सन्नश्चिदमेध्यमेध्यगो सन्नश्चिति सन्नश्चिदमेध्यम् च मेध्यगो सन्नश्चिति सन्नश्चिदमेध्यम् च सन्नश्यतीति सन्नश्यति मेध्यम् च मेध्यम् मेध्यम् चैवैव च मेध्यम् मेध्यम् चैव चैवैव चैवास्यास्यैव चैवास्य एवास्यास्यैवैवास्य मेध्यममेध्यमस्यैवैवास्य मेध्यम् अस्यामेध्यममेध्यमस्यास्यामेध्यम् च मेध्यमस्यास्यामेध्यम् च मेध्यम् च मेध्यममेध्यम् च व्यावर्तयति व्यावर्तयति च मेध्यममेध्यम् च व्यावर्तयति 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 च व्यावर्तयतीन्द्र इन्द्रो व्यावर्तयति च व्यावर्तयतीन्द्रः व्यावर्तयतीन्द्र इन्द्रो व्यावर्तयति व्यावर्तयतीन्द्रो वृत्राय वृत्रायेन्द्रो व्यावर्तयति व्यावर्तयतीन्द्रो वृत्राय व्यावर्तयतीति वि आवर्तयति इन्द्रो वृत्राय वृत्रायेन्द्र इन्द्रो वृत्राय वज्रम् वज्रम् वृत्रायेन्द्र इन्द्र वृत्राय वज्रम् वृत्राय वज्रम् वज्रम् वृत्राय वृत्राय वज्रम् प्रप्रवज्रम् वृत्राय वृत्राय वज्रम् प्र वज्रम् प्रप्रवज्रम् वज्रम् प्राहरदहरत्प्रवज्रम् वज्रम् प्राहरद प्राहरदहरत्प्रप्राहरत्सोहरत्प्रप्राहरत्सः अहरत्सोहरदहरत्सत्रेधा त्रेधासोहरदहरत्सत्रेधा सत्रेधा त्रेधासत्रेधा विवित्रेधासत्रेधावि त्रेधा विवित्रेधा त्रेधा व्यभवदभवद्वित्रेधा त्रेधा व्यभवद् व्यभवदभवद्दिव्यभवत्स्यस्थ्योभवद्दिव्यभवत्स्य अभवत्स्यस्थ्योभवदभवत्स्यस्तृतीयन्तृतीयज्ञस्थ्योभवदभवत्स्यस्तृतीयम् स्यस्तृतीयन्तृतीयज्ञस्थ्यस्तृतीयगोरथरथस्तृतीयज्ञस्थ्यस्थ्यस्तृतीयगोरथः तृतीयगोरथोरथस्तृतीयन्तृतीयगोरथस्तृतीयन्तृतीयगोरथस्तृतीयन्तृतीयगोरथस्तृतीयम् रथस्तृतीयन्तृतीयगोरथोरथस्तृतीयञ्योपोयोपस्तृतीयगोरथोरथस्तृतीयञ्योगः तृतीयञ्योपोयोपस्तृतीयन्तृतीयञ्योपस्तृतीयन्तृतीयञ्योपस्तृतीयन्तृतीयञ्योपस्तृतीयम् योपस्तृतीयन्तृतीयञ्योपोयोपस्तृतीयञ्जेयेतृतीयञ्योपोयोपस्तृतीयञ्जे ृतीयन्तश्चराहन्तश्चरायेतृतीयन्तश्चराहन्तश्चरायेतृतीयन्तश्चराहन्तश्चरायेतृतीयन्त अन्तःशरा इत्यन्तः शराः असीर्यन्तते देशीर्यन्तासीर्यन्तते शराश्शरास्ते सीर्यन्तासीर्यन्तते शराः ते शराश्शरास्ते ते शरा अभवन्नभवन् शरास्ते ते शरा अभवन् शरा अभवन्नभवन् शराश्शरा अभवन् तत्तदभवन् शराश्शरा अभवन् तत् अभवन् तत्तदभवन्नभवन् तच्छरानागो शराणाम् तदभवन्नभवन् तच्छराणाम् तच्छरानागोशराणान्तत्तच्छरानागोशरत्वगोशरत्वगोशराणान्तत्तच्छरानागोशरत्वम् शरानागोशरत्वगोशरत्वगोशरानागोशराणागोशरत्वम् वज्रो वज्रश्शरत्वगोशरानागोशराणागोशरत्वम् वज्रः शरत्वम् वज्रो वज्रश्शरत्वगोशरत्वम् वज्रो वै वै वज्रश्शरत्वगोशरत्वम् वज्रो वै शरत्वमिति शरात्वम् वज्रो वै वै वज्रो वज्रो वै शराश्शरा वै वज्रो वज्रो वै शराः शराश्शरा वै वै शराहक्षुक्षुच्छरा वै वै शराहक्षुत् शराहक्षुत्क्षुच्छराश्शराहक्षुत्खलु खलु क्षुत्खलु वै वै खलु क्षुत्क्षुत्खलु वै खलु वै वै खलु खलु वै मनुष्यस्य वै खलु खलु वै मनुष्यस्य वै मनुष्यस्य मनुष्यस्य वै वै मनुष्यस्य भ्रातृव्यो भ्रातृव्यो मनुष्यस्य वै वै मनुष्यस्य भ्रातृव्यः मनुष्यस्य भ्रातृव्यो भ्रातृव्यो मनुष्यस्य मनुष्यस्य भ्रातृव्यो यद्यद्भ्रातृव्यो मनुष्यस्य मनुष्यस्य भ्रातृव्यो यद् भ्रातृव्यो यद्यद्भ्रातृव्यो भ्रातृव्यो यच्छ रमये शरमये यद्भ्रातृव्यो भ्रातृव्यो यच्छ रमयेः यच्छ रमये शरमये यद्यच्छ रमये मेखला मेखला शरमये यद्यच्छ रमये मेखला शरमये मेखला मेखला शरमये शरमये मेखला भवति भवति मेखला शरमये शरमये मेखला भवति शरमयेति शरामयी मेखला भवति भवति मेखला मेखला भवति वज्रेण वज्रेण भवति मेखला मेखला भवति वज्रेण भवति वज्रेण वज्रेण भवति भवति वज्रेणैवैव वज्रेण भवति भवति वज्रेणैव वज्रेणैवैव वज्रेण वज्रेणैव साक्षात् साक्षादेव वज्रेण वज्रेणैव साक्षात्
एव साक्षात् साक्षादेवैव साक्षात् क्षुधम् क्षुधगो साक्षादेवैव साक्षात् क्षुधम् साक्षात् क्षुधम् क्षुधगो साक्षात् साक्षात् क्षुधम् भ्रातृव्यम् भ्रातृव्यम् क्षुधगो साक्षात् साक्षात् क्षुधम् भ्रातृव्यम् साक्षादिति साक्षात् क्षुधम् भ्रातृव्यम् भ्रातृव्यम् क्षुधम् क्षुधम् भ्रातृव्यम् मध्यतो मध्यतो भ्रातृव्यम् क्षुधम् क्षुधम् भ्रातृव्यम् मध्यतः भ्रातृव्यम् मध्यतो मध्यतो भ्रातृव्यम् भ्रातृव्यम् मध्यतो पापमध्यतो भ्रातृव्यम् भ्रातृव्यम् मध्यतोप मध्यतो पापमध्यतो मध्यतोपहते हतेप मध्यतो मध्यतोपहते अपहते हते पापहते त्रिवृत्त्रिवृद्धते पापहते त्रिवृत् हरे त्रिवृत्त्रिवृद्धते हते त्रिवृद्धवति भवति त्रिवृद्धते हते त्रिवृद्धवति त्रिवृद्धवति भवति त्रिवृत्त्रिवृद्धवति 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 त्रिवृत् त्रिवदित्रेवद भवति त्रिवृत्त्रिवृद्धवति भवति त्रिवृद्वै वै त्रिवृद्धवति भवति त्रिवृद्वै त्रिवृद्वै वै त्रिवृत्त्रिवृद्वै प्राणः प्राणो वै त्रिवृत्त्रिवृद्वै प्राणः त्रिवदित्रेवद वै प्राणः प्राणो वै प्राणस्त्रिवृतम् त्रिवृतम् प्राणो वै प्राणस्त्रिवृतम् प्राणस्त्रिवृतम् त्रिवृतम् प्राणः प्राणस्त्रिवृतमेवैव त्रिवृतम् प्राणः प्राणस्त्रिवृतमेव प्राण इति प्राणः त्रिवृतमेवैव त्रिवृतम् त्रिवृतमेव प्राणम् प्राणमेव त्रिवृतम् त्रिवृतमेव प्राणम् त्रिवृतमिति त्रिवृतम् एव प्राणम् प्राणमेवैव प्राणम् मध्यतो मध्यतः प्राणमेवैव प्राणम् मध्यतः प्राणम् मध्यतो मध्यतः प्राणम् प्राणम् मध्यतो यजमाने यजमाने मध्यतः प्राणम् प्राणम् मध्यतो यजमाने प्राणमिति प्राणम् मध्यतो यजमाने यजमाने मध्यतो मध्यतो यजमाने दधाति दधाति यजमाने मध्यतो मध्यतो यजमाने दधाति यजमाने दधाति दधाति यजमाने यजमाने दधाति पृथ्वी पृथ्वी दधाति यजमाने यजमाने दधाति पृथ्वी दधाति पृथ्वी पृथ्वी दधाति दधाति पृथ्वी भवति भवति पृथ्वी दधाति दधाति पृथ्वी भवति पृथ्वी भवति भवति पृथ्वी पृथ्वी भवति रज्जूनागो रज्जूनाम् भवति पृथ्वी पृथ्वी भवति रज्जूनाम् भवति रज्जो नागो रज्जूनाम् भवति भवति रज्जूनाम् व्यावृत्ति व्यावृत्ति रज्जूनाम् भवति भवति रज्जूनाम् व्यावृत्ति रज्जूनाम् व्यावृत्ति व्यावृत्ति रज्जो नागो रज्जूनाम् व्यावृत्ति मेखलया मेखलया व्यावृत्ति रज्जो नागो रज्जूनाम् व्यावृत्ति मेखलया व्यावृत्ति मेखलया मेखलया व्यावृत्ति व्यावृत्ति मेखलया यजमानम् यजमानम् मेखलया व्यावृत्ति व्यावृत्ति मेखलया यजमानम् व्यावृत्या इति आवृत्ति मेखलया यजमानम् यजमानम् मेखलया मेखलया यजमानम् दीक्षयति दीक्षयति यजमानम् मेखलया मेखलया यजमानम् दीक्षयति यजमानम् दीक्षयति दीक्षयति यजमानम् यजमानम् दीक्षयति योत्रेण योत्रेण दीक्षयति यजमानम् यजमानम् दीक्षयति योत्रेण दीक्षयति योत्रेण योत्रेण दीक्षयति दीक्षयति योत्रेण पत्नीम् पत्नीम् योत्रेण दीक्षयति दीक्षयति योत्रेण पत्नीम् योत्रेण पत्नीम् पत्नीम् योत्रेण योत्रेण पत्नीम् विसरत्वाय विसरत्वाय पत्नीम् योत्रेण योत्रेण पत्नीम् विसरत्वाय पत्नीम् विसरत्वाय विसरत्वाय पत्नीम् पत्नीम् विसरत्वाय यज्ञो यज्ञो विसरत्वाय पत्नीम् पत्नीम् विसरत्वाय यज्ञः विसरत्वाय यज्ञो यज्ञोमि सरत्वाय विसरत्वाय यज्ञो दक्षिणाम् दक्षिणा यज्ञोमि सरत्वाय विसरत्वाय यज्ञो दक्षिणाम् विसरत्वायमिसरत्वाय यज्ञो दक्षिणाम् दक्षिणा यज्ञो यज्ञो दक्षिणामभ्यभिदक्षिणाम् यज्ञो यज्ञो दक्षिणामभि दक्षिणामभ्यभिदक्षिणाम् दक्षिणामभ्यध्यायदध्यायदभिदक्षिणाम् दक्षिणामभ्यध्यायत् अभ्यध्यायदध्यायदभ्या अभ्यध्यायत्ताम् तामध्यायदभ्या अभ्यध्यायत्ताम् अध्यायत्ताम् तामध्यायदध्यायत्तागोसगोसम् तामध्यायदध्यायत्तागोसम् तागोसगोसन्ताम् तागोसमभवदभवत्सन्ताम् तागोसमभवत् समभवदभवत्सगोसमभवत्तत्तदभवत्सगोसमभवत्तद् अभवत्तत्तदभवदभवत्तदिन्द्र इन्द्रस्तदभवदभवत्तदिन्द्रः तदिन्द्र इन्द्रस्तत्तदिन्द्रोचायत चायदिन्द्रस्तत्तदिन्द्रोचायत् इन्द्रोचायत चायदिन्द्र इन्द्रोचायत्सोचायदिन्द्र इन्द्रोचायत्सः अजायत्सोचायत चायत्स्वमन्यता मन्यत सोचायत चायत्स्वमन्यता स्वमन्यता मन्यत ससामन्यत यो यो मन्यत ससामन्यत यः अमन्यत यो यो मन्यता मन्यत यो वै वै यो मन्यता मन्यत यो वै यो वै वै यो यो वा इत इतो वै यो यो वा इतः
वा इत इतो वै वा इतो निरिष्यते निरिष्यत इतो वै वा इतो निरिष्यते इतो निरिष्यते निरिष्यत इत इतो निरिष्यते स स निरिष्यत इत इतो निरिष्यते स निरिष्यते स स निरिष्यते निरिष्यते स इदमितगो स निरिष्यते निरिष्यते स इदम् स इदमितगो स इदम् भविष्यति भविष्यति इदगो स इदम् भविष्यति इदम् भविष्यति भविष्यतीतमिदम् भविष्यतीतीति भविष्यतीतमिदम् भविष्यतीति भविष्यतीतीति भविष्यति भविष्यतीति तान्तामिति भविष्यति भविष्यतीति ताम् इति तान्तामिति ऋताम् प्रप्रदामिति ऋताम् प्राम् प्रप्रदान्ताम् प्राविशदविषत्प्रदान्ताम् प्राविशत् प्राविशदविषत्प्रप्राविशत्तस्यास्तस्या अविषत्प्रप्राविशत्तस्याः अविषत्तस्यास्तस्या अविषदविषत्तस्या इन्द्र इन्द्रस्तस्या अविषदविषत्तस्या इन्द्रः तस्या इन्द्र इन्द्रस्तस्यास्तस्या इन्द्र एवैवेन्द्रस्तस्यास्तस्या इन्द्र एव इन्द्र एवैवेन्द्र इन्द्र एवाजायत जायतैवेन्द्र इन्द्र एवाजायत एवाजायत जायतैवैवाजायत ससो जायतैवैवाजायत सः अजायत ससो जायत जायत सो मन्यता मन्यत सो जायत जायत सो मन्यत स्वमन्यता मन्यत स्वमन्यत यो यो मन्यत स स्वमन्यतय अमन्यत यो यो मन्यता मन्यत यो वै वै यो मन्यता मन्यत यो वै यो वै वै यो यो वै मन्मन् वै यो यो वै मत् वै मन्मद्वै वै मदित इतो मद्वै वै मदितः मदित इतो मन्मदितो परो पर इतो मन्मदितो परः इतो परो पर इत इतो परो जनिष्यते जनिष्यते पर इत इतो परो जनिष्यते अपरोजनिष्यते जनिष्यते परोपरो जनिष्यते स स जनिष्यते परोपरो जनिष्यते स जनिष्यते स स जनिष्यते जनिष्यते स इदमितगुं स जनिष्यते जनिष्यते स इदम् स इदमितगुं स इदम् भविष्यति भविष्यति इदगुं स इदम् भविष्यति इदम् भविष्यति भविष्यति इदमिदम् भविष्यतीति भविष्यति इदमिदम् भविष्यतीति भविष्यतीति भविष्यति भविष्यति तदस्यास्तस्या इति भविष्यति भविष्यति तदस्या इति तस्यास्तस्यादिते तदस्या अनुमुष्यानमुष्यस्यादिते तदस्या अनुमुष्य अस्या अनुमुष्यानमुष्यतस्यास्तस्या अनुमुष्ययोनिञ्जोनिमनुमुष्यतस्यास्तस्या अनुमुष्ययोनिम् अनुमुष्ययोनिञ्जोनिमनुमुष्यानुमुष्ययोनिमायोनिमनुमुष्यानमुष्ययोनिमा अनुमुष्येत्यनुमुष्य योनिमायोनिञ्जोनिमाच्छनदच्छनदायोनिञ्जोनिमाच्छनद आच्छनदच्छनदाच्छनत्सासाच्छनदाच्छनत्सा अच्छनत्सा साक्षरदक्षरत्सा सोतमशा सोतमशा साक्षरदक्षरत्सा सोतमशा सा सोतमशा सोतमशा सा सोतमशा भवद भवत् सोतमशा सा सोतमशा भवत् सोतमशा भवद भवत् सोतमशा सोतमशा भवत् तत्तद भवत् सोतमशा सोतमशा भवत्तत् सोतमशेति सोतमशा भवत्तत्तद भवद भवत्तत् सोतमशायी सोतमशायी तद भवद भवत्तत् सोतमशायी तत्सोतमशायी सोतमशायी तत्त्वत्सोतमशायी जन्म जन्म सोतमशायी तत्तत्सोतमशायी जन्म सोतमशायी जन्म जन्म सोतमशायी सोतमशायी जन्मतान्तान् जन्म सोतमशायी सोतमशायी जन्मताम् सोतमशाया इति सोतमशायी जन्मतान्तान् जन्म जन्मता गोहस्ते हस्ते तान् जन्म जन्मता गोहस्ते तागोहस्ते हस्ते तान् तागोहस्तेनि हस्ते तान् तागोहस्तेनि हस्तेनि हस्ते हस्तेऽन्यवेष्टेतावेष्टेतनि हस्ते हस्तेऽन्यवेष्टेतावेष्टेतनि न्यवेष्टेतताम् तामवेष्टेतनि न्यवेष्टेतताम् अवेष्टेतताम् तामवेष्टेतावेष्टेतताम् मृगेषु मृगेषु तामवेष्टेतावेष्टेतताम् मृगेषु ताम् मृगेषु मृगेषु तान् ताम् मृगेषु निनि मृगेषु तान् ताम् मृगेषु नि मृगेषु निनि मृगेषु मृगेषु न्यदधात् धान्य मृगेषु मृगेषु न्यदधात् न्यदधादधान्यन्यदधात्सा कृष्णविषाणा कृष्णविषाणा सादधादधात्सा कृष्णविषाणा सा कृष्णविषाणा कृष्णविषाणा सा कृष्णविषाणा भवद भवत् कृष्णविषाणा सा कृष्णविषाणा भवद् कृष्णविषाणा भवद भवत् कृष्णविषाणा कृष्णविषाणा भवदिन्द्रस्येन्द्रस्याभवत् कृष्णविषाणा कृष्णविषाणा भवदिन्द्रस्य कृष्णविषाणेति कृष्णविषाणा भवदिन्द्रस्येन्द्रस्याभवद भवदिन्द्रस्य यो निर्यो निरिन्द्रस्याभवद भवदिन्द्रस्य योनिः इन्द्रस्य यो निर्यो निरिन्द्रस्येन्द्रस्य यो निरस्य यो निरिन्द्रस्येन्द्रस्य यो निरसि यो निरस्य यो निर्यो निरसि मामासि यो निर्यो निरसि मा असि मामास्य सि मामा मामास्य सि मामाः
హిగుంసేర్మాహిగుంసేర్దీతి కృష్ణం షాణాం కృష్ణం షాణామితి హిగుంసేర్హిగుంసేర్ది కృష్ణం షాణాం ఇది కృష్ణ విషాణాం కృష్ణ విషాణామితి కృష్ణ విషాణాం ప్రకృష్ణ విషాణామితి కృష్ణ విషాణాం ప్ర కృష్ణవిషాణాం ప్రకృష్ణవిషాణాం కృష్ణవిషాణాం ప్రయచ్చతి యచ్చతి ప్రకృష్ణవిషాణాం కృష్ణవిషాణాం ప్రయచ్చతి కృష్ణవిషాణామితి కృష్ణ విషాణాం ప్రయచ్చతి యచ్చతి ప్రప్రయచ్చతి సయోని సయోని యచ్చతి ప్రప్రయచ్చతి సయోని యచ్చతి సయోని సయోని యచ్చతి యచ్చతి సయోని మేవైవ సయోని యచ్చతి యచ్చతి సయోనిమేవ సయోనిమేవైవ సయోని సయోనిమేవ యజ్ఞం యజ్ఞమేవ సయోని సయోనిమేవ యజ్ఞం దక్షిణాగుంసయోనిం పామనం భావుగా ప్రజాస్య
पामनम् भावुका इति पामनम् भावुकाः प्रजास्यश्च प्रजाः प्रजास्यर्यद्यत्स्यः प्रजाः प्रजास्यर्यद् प्रजा इति प्राजाः स्यर्यद्यत्स्यर्यत्स्मयेदस्मयेदयत्स्यर्यत्स्मयेदस्मयेद यद्यत्स्मयेदनग्नम् भावुकालग्नम् भावुका स्मयेदयद्यत्स्मयेदग्नम् भावुकाः स्मयेदलग्नम् भावुकालग्नम् भावुका स्मयेदस्मयेदलग्नम् भावुका कृष्णविषाणया कृष्णविषाणया नग्नम् भावुका स्मयेदस्मयेदलग्नम् भावुका कृष्णविषाणया लग्नम् भावुकाः कृष्णविषाणया कृष्णविषाणया लग्नम् भावुका लग्नम् भावुकाः कृष्णविषाणया कण्डूयते कण्डूयते कृष्णविषाणया लग्नम् भावुका लग्नम् भावुकाः कृष्णविषाणया कण्डूयते लग्नम् भावुका इति लग्नम् भावुकाः कृष्णविषाणया कण्डूयते कण्डूयते कृष्णविषाणया कृष्णविषाणया कण्डूयते विगृह्या विगृह्य कण्डूयते कृष्णविषाणया कृष्णविषाणया कण्डूयते विगृह्य कृष्णविषाणयेति कृष्णविषाणया कण्डूयते विगृह्या विगृह्य कण्डूयते कण्डूयते विगृह्य स्मयते स्मयते विगृह्य कण्डूयते कण्डूयते विगृह्य स्मयते अविगृह्य स्मयते स्मयते विगृह्या विगृह्य स्मयते प्रजानाम् प्रजानाः स्मयते विगृह्या विगृह्य स्मयते प्रजानाम् अविगृह्येत्यभिगृह्या स्मयते प्रजानाम् प्रजानाः स्मयते स्मयते प्रजानाम् गोपीथाय गोपीथाय प्रजानाः स्मयते स्मयते प्रजानाम् गोपीथाय प्रजानाम् गोपीथाय गोपीथाय प्रजानाम् प्रजानाम् गोपीथाय न गोपीथाय प्रजानाम् प्रजानाम् गोपीथाय न प्रजानामिति प्राजानाम् गोपीथाय न गोपीथाय गोपीथाय न पुरा पुरा न गोपीथाय गोपीथाय न पुरा पुरा पुराणन पुरा दक्षिणाभ्यो दक्षिणाभ्यः पुराणन पुरा दक्षिणाभ्यः पुरा दक्षिणाभ्यो दक्षिणाभ्यः पुरा पुरा दक्षिणाभ्यो नेदोर्नेदोर्दक्षिणाभ्यः पुरा पुरा दक्षिणाभ्यो नेदोः दक्षिणाभ्यो नेदोर्नेदोर्दक्षिणाभ्यो दक्षिणाभ्यो नेदोः कृष्णविषाणान् कृष्णविषाणान्नेदोर्दक्षिणाभ्यो दक्षिणाभ्यो नेदोः कृष्णविषाणाम् कृष्णविषाणाम् कृष्णविषाणान्येतोर्नेदो कृष्णविषाणामवा कृष्णविषाणान्येतोर्नेदो कृष्णविषाणामवा कृष्णविषाणामवा कृष्णविषाणाम् कृष्णविषाणामवचुदेच्युते तव कृष्णविषाणाम् कृष्णविषाणामवचुदे कृष्णविषाणामित कृष्णविषाणाम् अवचुदेच्युदेदवावचुदेद्यद्यच्युदेदवावचुदेद्यत् श्रुतेत्यद्यच्छुतेच्छुतेद्यत्पुरा पुरा यच्छुतेच्छुतेद्यत्पुरा यत्पुरा पुरा यद्यत्पुरा दक्षिणाभ्यो दक्षिणाभ्यः पुरा यद्यत्पुरा दक्षिणाभ्यः पुरा दक्षिणाभ्यो दक्षिणाभ्यः पुरा पुरा दक्षिणाभ्यो नेतोर्नेतोर्दक्षिणाभ्यः पुरा पुरा दक्षिणाभ्यो नेतोः दक्षिणाभ्यो नेतोर्नेतोर्दक्षिणाभ्यो दक्षिणाभ्यो नेतोः कृष्णविषाणान् कृष्णविषाणान्नेतोर्दक्षिणाभ्यो दक्षिणाभ्यो नेतोः कृष्णविषाणाम् नेतोः कृष्णविषाणान् कृष्णविषाणान्नेतोर्नेतोः कृष्णविषाणामवचृते कृष्णविषाणान्नेतोर्नेतोः कृष्णविषाणामवचृते कृष्णविषाणामवचते प्रजानाम् प्रजानाय्यो नर्योनि प्रजानाम् परापादुका परापादुका प्रजानाय्यो नर्योनि प्रजानाम् परापादुका प्रजानाम् परापादुका परापादुका प्रजानाम् प्रजानाम् परापादुका स्यात् स्यात् परापादुका प्रजानाम् प्रजानाम् परापादुका स्यात् प्रजानामिति प्राजानाम् परापादुका स्यात् स्यात् परापादुका परापादुका स्यान्नेतासु नेतासु स्यात् परापादुका परापादुका स्यान्नेतासु परापादुकेति परापादुका स्यान्नेतासु नेतासु स्यात् स्यान्नेतासु दक्षिणासु दक्षिणासु नेतासु स्यात् स्यान्नेतासु दक्षिणासु नेतासु दक्षिणासु दक्षिणासु नेतासु नेतासु दक्षिणासु चात्वारे चात्वारे दक्षिणासु नेतासु नेतासु दक्षिणासु चात्वारे
దక్షిణాసు చాత్వాదే చాత్వాదే దక్షిణాసు దక్షిణాసు చాత్వాదే కృష్ణ విషాణాం చాత్వాదే దక్షిణాసు దక్షిణాసు చాత్వాదే కృష్ణ విషాణాం చాత్వాదే కృష్ణ విషాణాం చాత్వాదే చాత్వాదే కృష్ణ విషాణాం ప్రకృష్ణ విషాణాం చాత్వాదే చాత్వాదే కృష్ణ విషాణాం ప్ర కృష్ణ విషాణాం ప్రకృష్ణ విషాణాం కృష్ణ విషాణాం ప్రాస్యత్యస్య ప్రకృష్ణ విషాణాం కృష్ణ విషాణాం ప్రాస్యతి కృష్ణ విషాణామితి కృష్ణ విషాణాం ప్రాస్యత్యస్య ప్రప్రాస్యతి యోనిర్యోనిరస్య ప్రప్రాస్యతి యోనిః అస్య యోనిర్యోనిరస్యత్యస్య యోనిర్వై వై యోనిరస్యత్యస్య యోనిర్వై యోనిర్వై వై యోనిర్యోనిర్వై యజ్ఞస్య యజ్ఞస్య వై యోనిర్యోనిర్వై యజ్ఞస్య వై యజ్ఞస్య యజ్ఞస్య వై వై యజ్ఞస్య చాత్వారం చాత్వారం యజ్ఞస్య వై వై యజ్ఞస్య చాత్వారం యజ్ఞస్య చాత్వారం చాత్వారం యజ్ఞస్య యజ్ఞస్య చాత్వారం యోనిర్యోనిశ్చాత్వారం యజ్ఞస్య యజ్ఞస్య చాత్వారం యోని చాత్వారం యోనిర్యోనిశ్చాత్వారం చాత్వారం యోనిః కృష్ణ విషాణ కృష్ణ విషాణ యోనిశ్చాత్వారం చాత్వారం యోనిః కృష్ణ విషాణ యోనిః కృష్ణ విషాణ కృష్ణ విషాణ యోనిర్యోనిః కృష్ణ విషాణ యోనో యోనో కృష్ణ విషాణ యోనిర్యోనిః కృష్ణ విషాణ యోనోః కృష్ణ విషాణ యోనో యోనో కృష్ణ విషాణ కృష్ణ విషాణ యోనా వేవైవ యోనో కృష్ణ విషాణ కృష్ణ విషాణ యోనా వేవ కృష్ణ విషాణేతి కృష్ణ విషాణ యోనా వేవైవ యోనో యోనా వేవ యోనియోని వేవ యోనో యోనా వేవ యోని యజ్ఞస్య యజ్ఞస్య దధాతి యజ్ఞస్య యజ్ఞస్య దధాతి యజ్ఞస్య యజ్ఞస్య దధాతి యజ్ఞస్య యజ్ఞస్య దధాతి యజ్ఞస్య సయోనిత్రాయ వాక్వై దేవేభ్యో వై వై దేవేభ్యో పాపదేవేభ్యో వై వై దేవేభ్యో పాపదేవేభ్యో దేవేభ్యో పాక్రామదక్రామదపదేవేభ్యో దేవేభ్యో పాక్రామద అదిష్టమానాసా సాదిష్టమానాదిష్టమానాసా వనస్పదేను వనస్పదేన్ సాదిష్టమానాదిష్టమానాసా వనస్పదేను సా వనస్పదేను వనస్పదేన్ సా సా వనస్పదేన్ ప్ర ప్ర వనస్పదేన్ సా సా వనస్పదేన్ ప్ర అనస్పదేన్ ప్ర ప్ర వనస్పదేను వనస్పదేన్ ప్ర విశద విశత్ ప్ర వనస్పదేను వనస్పదేన్ ప్ర విశద విశత్ ప్ర ప్ర విశత్ సా సా విశత్ ప్ర ప్ర విశత్ సా అభిషత్సా సా విశద విశత్సైషా సా విశద విశత్సైషా సైషైషా సా సైషా వాగ్వాగేషా సా సైషా వాగ్ ఏషా వాగ్వాగేషైషా వాగ్వనస్పతిషు వనస్పతిషు వాగేషైషా వాగ్వనస్పతిషు వాగ్వనస్పతిషు వనస్పతిషు వాగ్వాగ్వనస్పతిషు వదతి వనస్పతిషు వదతి వదతి వనస్పతిషు వదతి యా యా వదతి వనస్పతిషు వనస్పతిషు వదతి యా వదతి యా యా వదతి వదతి యా దుందభో దుందభో యా వదతి వదతి యా దుందభో యా దుందభో దుందభో యా యా దుందభో యా యా దుందభో యా దుందభో యా యా దుందభో యా తోణవే తోణవే యా దుందభో దుందభో యా తోణవే యా తోణవే తోణవే యా తోణవే యా తోణవే యా తోణవే యా తోణవే యా తోణవే తోణవే యా వీణా యాన్ వీణా యాన్ యా తోణవే తోణవే యా వీణా యాం యా వీణా యాన్ యా వీణా యాన్ యద్యద్ వీణా యాన్ యా వీణా యాన్ యద్
वीणायां यद्यद्वीणायां वीणायां यद्दीक्षितदण्डं यद्वीणायां वीणायां यद्दीक्षितदण्डम् यद्दीक्षितदण्डम् दीक्षितदण्डम् यद्यद्दीक्षितदण्डम् प्रयच्छति प्रयच्छति दीक्षितदण्डम् यद्यद्दीक्षितदण्डम् प्रयच्छति दीक्षितदण्डम् प्रयच्छति प्रयच्छति दीक्षितदण्डम् दीक्षितदण्डम् प्रयच्छति वाचम् वाचम् प्रयच्छति दीक्षितदण्डम् दीक्षितदण्डम् प्रयच्छति वाचम् दीक्षितदण्डमिति दीक्षितदण्डम् प्रयच्छति वाचम् वाचम् प्रयच्छति प्रयच्छति वाचमेवैव वाचम् प्रयच्छति प्रयच्छति वाचमेव प्रयच्छतीति प्रायच्छति वाचमेवैव वाचम् वाचमेव वा वैव वाचम् वाचमेव वा एवा वा वैवै वावरुन्धे रुन्धे वैवै वावरुन्धे अवरुन्धे रुन्धे वावरुन्ध औदुम्बर औदुम्बर रुन्धे वावरुन्ध औदुम्बर रुन्ध औदुम्बर औदुम्बर रुन्धे रुन्ध औदुम्बर भवति भवत्यौदुम्बर रुन्धे रुन्ध औदुम्बर भवति औदुम्बर भवति भवत्यौदुम्बर औदुम्बर भवत्योर्गोर्भवत्यौदुम्बर औदुम्बर भवत्योर् भवत्योर्गोद्भवति भवत्योर्ग्वै वा ओर्ध्वति भवत्योर्ग्वै ओर्ग्वै वा ओर्गोर्ग्वा उदुम्बर उदुम्बरो वा ओर्गोर्ग्वा उदुम्बरः वा उदुम्बर उदुम्बरो वै वा उदुम्बर ऊर्जमूर्जमुदुम्बरो वै वा उदुम्बर ऊर्जम् उदुम्बर ऊर्जमूर्जमुदुम्बर उदुम्बर ऊर्जमेवैवोर्जमुदुम्बर उदुम्बर ऊर्जमेव ऊर्जमेवैवोर्जमूर्जमेव वा वैवोर्जमूर्जमेव वा एवा वा वैवै वावरुन्धे रुन्धे वैवै वावरुन्धे अवरुन्धे रुन्धे वावरुन्धे मुखेन मुखेन रुन्धे वावरुन्धे मुखेन रुन्धे मुखेन मुखेन रुन्धे रुन्धे मुखेन संवितः संवितो मुखेन रुन्धे रुन्धे मुखेन संवितः मुखेन संवितः संवितः मुखेन मुखेन संवितः भवति भवति संवितः मुखेन मुखेन संवितः भवति संवितो भवति भवति संवितः संवितः भवति मुखतो मुखतो भवति संवितः संवितः भवति मुखतः संयत इति संहितः भवति मुखता मुखता भवति भवति मुखत एवैव मुखता भवति भवति मुखत एव मुखत एवैव मुखता मुखत एवास्मास्मा एव मुखता मुखत एवास्मै एवास्मास्मा एवैवास्मा ऊर्जमूर्जमस्मा एवैवास्मा ऊर्जम् अस्मा ऊर्जमूर्जमस्मास्मा ऊर्जम् दधाति दधात्योर्जमस्मास्मा ऊर्जम् दधाति ऊर्जम् दधाति दधात्योर्जमोर्जम् दधाति तस्मात् तस्मात् दधात्योर्जमोर्जम् दधाति तस्मात् दधाति तस्मात् तस्मात् दधाति दधाति तस्मान्मुखतो मुखतस्तस्मात् दधाति दधाति तस्मान्मुखतः तस्मान्मुखतो मुखतस्तस्मात् तस्मान्मुखत ऊर्जोर्जामुखतस्तस्मात् तस्मान्मुखत ऊर्जा मुखत ऊर्जोर्जा मुखत मुखत ऊर्जा भुञ्जते भुञ्जत ऊर्जा मुखत मुखत ऊर्जा भुञ्जते ऊर्जा भुञ्जते भुञ्जत ऊर्जोर्जा भुञ्जते क्रीते क्रीते भुञ्जत ऊर्जोर्जा भुञ्जते क्रीते भुञ्जते क्रीते क्रीते भुञ्जते भुञ्जते क्रीते सोमे सोमे क्रीते भुञ्जते भुञ्जते क्रीते सोमे क्रीते स्वामे स्वामे क्रीते क्रीते स्वामे मैत्रावरुणाय मैत्रावरुणाय स्वामे क्रीते क्रीते स्वामे मैत्रावरुणाय स्वामे मैत्रावरुणाय मैत्रावरुणाय स्वामे स्वामे मैत्रावरुणाय दण्डम् दण्डम् मैत्रावरुणाय स्वामे स्वामे मैत्रावरुणाय दण्डम् मैत्रावरुणाय दण्डम् दण्डम् मैत्रावरुणाय मैत्रावरुणाय दण्डम् रप्रदण्डम् मैत्रावरुणाय मैत्रावरुणाय दण्डम् प्र मैत्रावरुणायेति मैत्रावरुणाय दण्डम् रप्रदण्डम् दण्डम् प्रयच्छति प्रदण्डम् दण्डम् प्रयच्छति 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 मैत्रावरुणो मैत्रावरुणो यच्छति प्रयच्छति मैत्रावरुणः यच्छति मैत्रावरुणो मैत्रावरुणो यच्छति यच्छति मैत्रावरुणो हि मैत्रावरुणो यच्छति यच्छति मैत्रावरुणो हि मैत्रावरुणो हि मैत्रावरुणो मैत्रावरुणो हि पुरस्तात् पुरस्ताद्धि मैत्रावरुणो मैत्रावरुणो हि पुरस्ताद् मैत्रावरुण इति मैत्रावरुणः हि पुरस्तात् पुरस्ताद्धे पुरस्तादृत्विभ्य ऋत्विभ्यः पुरस्ताद्धे पुरस्तादृत्विभ्यः पुरस्तादृत्विभ्य ऋत्विभ्यः पुरस्तात् पुरस्तादृत्विभ्यो वाचम् वाचमृत्विभ्यः पुरस्तात् पुरस्तादृत्विभ्यो वाचम्
అర్తృభ్యోవాచం వాచమిర్తృభ్య అర్తృభ్యోవాచం విభజతి విభజతి వాచమిర్తృభ్య అర్తృభ్యోవాచం విభజతి వాచం విభజతి విభజతి వాచం విభజతి తాన్ తాన్ విభజతి వాచం విభజతి తాం విభజతి తాన్ తాన్ విభజతి విభజతి తామృత్యుజ అర్తృజస్తాం విభజతి విభజతి తామృత్యుజ విభజతి విభజతి తామృత్యుజ అర్తృజస్తాం తామృత్యుజో యజమానే యజమాన అర్తృజస్తాం తామృత్యుజో యజమానే అర్తృజో యజమానే యజమాన అర్తృజ అర్తృజో యజమానే ప్రతి ప్రతి యజమాన అర్తృజ అర్తృజో యజమానే ప్రతి యజమానే ప్రతిప్రతిజమానే యజమానే ప్రతిష్టాపయంతి స్థాపయంతి ప్రతిజమానే యజమానే ప్రతిష్టాపయంతి ప్రతిష్టాపయంతి స్థాపయంతి ప్రతి ప్రతిష్టాపయంతి స్వాహా స్వాహా స్థాపయంతి ప్రతి ప్రతిష్టాపయంతి స్వాహా స్థాపయంతి స్వాహా స్వాహా స్థాపయంతి స్థాపయంతి స్వాహా యజ్ఞం యజ్ఞకు స్వాహా స్థాపయంతి స్థాపయంతి స్వాహా యజ్ఞం స్వాహా యజ్ఞం యజ్ఞకు స్వాహా స్వాహా యజ్ఞం మనసా మనసా యజ్ఞకు స్వాహా స్వాహా యజ్ఞం మనసా యజ్ఞం మనసా మనసా యజ్ఞం యజ్ఞం మనసేది మనసా యజ్ఞం యజ్ఞం మనసేది మనసేది మనసా మనసేత్యాహేది మనసా మనసేత్యాహ ఇత్యాహేదిత్యాహ మనసా మనసా హేదిత్యాహ మనసా ఆహ మనసా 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 హి మనసా మనసా హి మనసా హి మనసా మనసా హి పురుష పురుషో హి మనసా మనసా హి పురుష హి పురుష పురుషో హి పురుషో యజ్ఞం యజ్ఞం పురుషో హి పురుషో యజ్ఞం పురుషో యజ్ఞం యజ్ఞం పురుష పురుషో యజ్ఞమభిగచ్చత్యభిగచ్చది యజ్ఞం పురుష పురుషో యజ్ఞమభిగచ్చది యజ్ఞమభిగచ్చత్యభిగచ్చది యజ్ఞం యజ్ఞమభిగచ్చది స్వాహా స్వాహా భిగచ్చది యజ్ఞం యజ్ఞమభిగచ్చది స్వాహా అభిగచ్చది స్వాహా స్వాహా భిగచ్చత్యభిగచ్చది స్వాహా ద్యావా పృథివేభ్యాంద్యావా పృథివేభ్యాగస్వాహాభిగచ్చత్యభిగచ్చది స్వాహా ద్యావా పృథివేభ్యాంద్యావా పృథివేభ్యాగస్వాహా స్వాహా ద్యావా పృథివేభ్యామిది ద్యావా పృథివేభ్యాగస్వాహా స్వాహా ద్యావా పృథివేభ్యామిది ద్యావా పృథివేభ్యామిది ద్యావా పృథివేభ్యాంద్యావా పృథివేభ్యామిత్యాహ హే ద్యావా పృథివేభ్యాంద్యావా పృథివేభ్యామిత్యాహ ద్యావా పృథివేభ్యామిది ద్యావా పృథివేభ్యాహ ఇత్యాహేదిత్యాహద్యావా పృథివ్యోద్యావా పృథివ్యోరాహేదిత్యాహద్యావా పృథివ్యోహద్యావా పృథివ్యోద్యావా పృథివ్యోరాహ హద్యావా పృథివ్యోరిహిత్యావా పృథివ్యోరాహ హద్యావా పృథివ్యోరిహి ద్యావా పృథివ్యోరిహిత్యావా పృథివ్యోద్యావా పృథివ్యోరిహి యజ్ఞో యజ్ఞో హద్యావా పృథివ్యోద్యావా పృథివ్యోరిహి యజ్ఞావా పృథివ్యోరిహిత్యావా పృథివ్యోహ యజ్ఞో యజ్ఞో హి యజ్ఞస్వాహా స్వాహా యజ్ఞో హి యజ్ఞస్వాహా యజ్ఞస్వాహా స్వాహా యజ్ఞో యజ్ఞస్వాహోరో స్వాహా యజ్ఞో యజ్ఞస్వాహోరో స్వాహోరో స్వాహా స్వాహోరోరంతరిక్షాదంతరిక్షాధురో స్వాహా స్వాహోరోరంతరిక్షాదురోరంతరిక్షాదంతరిక్షాధురోరోరంతరిక్షాదిరోరోరంతరిక్షాదిరోరోరంతరిక్షాది అంతరిక్షాదిత్యంతరిక్షాదిత్యాహేత్యంతరిక్షాదిత్యాహేత్యాహాంతరిక్షేంతరిక్షాహేత్యాహాంతరిక్షేహి యజ్ఞస్వాహా స్వాహా యజ్ఞో యజ్ఞస్వాహా యజ్ఞం యజ్ఞగ్రస్వాహా యజ్ఞో యజ్ఞస్వాహా యజ్ఞం స్వాహా యజ్ఞం యజ్ఞగ్రస్వాహా స్వాహా యజ్ఞం వాదాత్ వాదాత్ యజ్ఞగ్రస్వాహా స్వాహా యజ్ఞం వాదాత్ యజ్ఞం వాదాత్ వాదాత్ యజ్ఞం యజ్ఞం వాదాదా వాదాత్ యజ్ఞం యజ్ఞం వాదాదా వాదాదా వాదాత్ వాదాదారభేరభా వాదాత్ వాదాదారభే ఆరభేరభ ఆరభైరీతిరభ ఆరభైది అభైతీతరభైర్వైత్యాహేతరభైర్వైత్యాహేతీత్యాహాయమయమాహేదీత్యాహాయం వావయమాహాయం వావ అయం వావవాయమయం వావయో యో వావాయమయం వావయ వావయో యో వావవావయః పవతే పవతే యో వావవావయః పవతే యః పవతే పవతే యో యః పవతే స పవతే యో యః పవతే స భవతే స భవతే భవతే స యజ్ఞో యజ్ఞస్ భవతే భవతే స యజ్ఞ స యజ్ఞో యజ్ఞస్ స యజ్ఞస్తం తం యజ్ఞస్ స యజ్ఞస్తం యజ్ఞస్తం తం యజ్ఞో యజ్ఞస్తమేవ యజ్ఞో యజ్ఞస్తమేవ
तमेवैव तन्तमेव साक्षात् साक्षादेव तन्तमेव साक्षात् एव साक्षात् साक्षादेवैव साक्षादा साक्षादेवैव साक्षादा साक्षादा साक्षात् साक्षादारभते रमदः साक्षात् साक्षादारभते साक्षादिति साक्षात् आरभते रमद आरभते मुष्टि मुष्टिरभद आरभते मुष्टि रभदे मुष्टि मुष्टिरभदे रभदे मुष्टिकरोति करोति मुष्टिरभदे रभदे मुष्टिकरोति मुष्टिकरोति करोति मुष्टि मुष्टिकरोति वाचम् वाचम् करोति मुष्टि मुष्टिकरोति वाचम् मुष्टि इति मुष्टि करोति वाचम् वाचम् करोति करोति वाचम् यच्छति यच्छति वाचम् करोति करोति वाचम् यच्छति वाचम् यच्छति यच्छति वाचम् वाचम् यच्छति यज्ञस्य यज्ञस्य यच्छति वाचम् वाचम् यच्छति यज्ञस्य यच्छति यज्ञस्य यज्ञस्य यच्छति यच्छति यज्ञस्य धृत्यै धृत्यै यज्ञस्य यच्छति यच्छति यज्ञस्य धृत्यै यज्ञस्य धृत्यै धृत्यै यज्ञस्य यज्ञस्य धृत्यादीक्षिष्टादीक्षिष्टधृत्यै यज्ञस्य यज्ञस्य धृत्यादीक्षिष्ट धृत्यादीक्षिष्टादीक्षिष्टधृत्यै धृत्यादीक्षिष्टायमयमदीक्षिष्टधृत्यै धृत्यादीक्षिष्टायम् अदीक्षिष्टायमयमदीक्षिष्टादीक्षिष्टायम् ब्राह्मणो ब्राह्मणोयमदीक्षिष्टादीक्षिष्टायम् ब्राह्मणः अयम् ब्राह्मणो ब्राह्मणोयमयम् ब्राह्मण इदेति ब्राह्मणोयमयम् ब्राह्मण इति ब्राह्मण इदेति ब्राह्मणो ब्राह्मण इति त्रस्त्रिरिति ब्राह्मणो ब्राह्मण इति त्रिः इति त्रस्त्रिरिति त्रिर्भागुंशु भागुंशत्रिरिति त्रिर्भागुंशु त्रिर्भागुंशु भागुंशत्रिस्त्रिर्भागुस्वाहाहो भागुंशत्रिस्त्रिर्भागुस्वाहा भागुस्वाहाहो भागुंशु भागुस्वाह देवेभ्यो देवेभ्य आहो भागुंशु भागुस्वाह देवेभ्यः वागुंशु आह देवेभ्यो देवेभ्य आहाह देवेभ्य एवैव देवेभ्य आहाह देवेभ्य एव देवेभ्य एवैव देवेभ्यो देवेभ्य एवैनमेनमेव देवेभ्यो देवेभ्य एवैनम् एवैनमेनमेवैवैनम् प्रप्रैनमेवैवैनम् प्रा एनम् प्रप्रैनमेनम् प्राहः प्रैनमेनम् प्राह प्राहः प्रप्राहत्रिस्त्रिराः प्रप्राहत्रिः आहत्रिस्त्रिराः हत्रिरुच्चैरुच्चैस्त्रिराः हत्रिरुच्चैः त्रिरुच्चैरुच्चैस्त्रिस्त्रिरुच्चैरुभये उभयेभ्य उच्चैस्त्रिस्त्रिरुच्चैरुभयेभ्यः उच्चैरुभयेभ्य उभयेभ्य उच्चैरुच्चैरुभयेभ्य एवैवोभयेभ्य उच्चैरुच्चैरुभयेभ्य एव उभयेभ्य एवैवोभयेभ्य उभयेभ्य एवैनमेनमेवोभयेभ्य उभयेभ्य एवैनम् एवैनमेनमेवैवैनम् देवमनुष्येभ्यो देवमनुष्येभ्य एनमेवैवैनम् देवमनुष्येभ्यः एनम् देवमनुष्येभ्यो देवमनुष्येभ्य एनमेनम् देवमनुष्येभ्यः प्रप्रदेवमनुष्येभ्य एनमेनम् देवमनुष्येभ्यः प्र देवमनुष्येभ्यः प्रप्रदेवमनुष्येभ्यो देवमनुष्येभ्यः प्राहः प्रदेवमनुष्येभ्यो देवमनुष्येभ्यः प्राह देवमनुष्येभ्य इति देवमनुष्येभ्यः प्राहः प्रप्राहननाः प्रप्राहन आहननाः हनपुरा पुराणाः हनपुरा न पुरा पुराणनपुरानक्षत्रेभ्यो नक्षत्रेभ्यः पुराणनपुरानक्षत्रेभ्यः पुरानक्षत्रेभ्यो नक्षत्रेभ्यः पुरा पुरानक्षत्रेभ्यो वाचम् वाचम् नक्षत्रेभ्यः पुरा पुरानक्षत्रेभ्यो वाचम् नक्षत्रेभ्यो वाचम् वाचम् नक्षत्रेभ्यो नक्षत्रेभ्यो वाचम् विविवाचम् नक्षत्रेभ्यो नक्षत्रेभ्यो वाचम् वि वाचम् विविवाचम् वाचम् विसृजेत् सृजेद्विवाचम् वाचम् विसृजेत् विसृजेत् सृजेद्विसृजेद्यद्यत्सृजेद्विसृजेद्यद् सृजेद्यद्यत्सृजेत्सृजेद्यत्पुरापुरायत्सृजेत्सृजेद्यत्पुरा यत्पुरापुरायद्यत्पुरा नक्षत्रेभ्यो नक्षत्रेभ्यः पुरायद्यत्पुरा नक्षत्रेभ्यः पुरानक्षत्रेभ्यो नक्षत्रेभ्यः पुरापुरा नक्षत्रेभ्यो वाचम् वाचम् नक्षत्रेभ्यः पुरापुरा नक्षत्रेभ्यो वाचम् नक्षत्रेभ्यो वाचम् वाचम् नक्षत्रेभ्यो नक्षत्रेभ्यो वाचम् विसृजेत् विसृजेत् वाचम् नक्षत्रेभ्यो नक्षत्रेभ्यो वाचम् विसृजेत् वाचम् विसृजेत् विसृजेत् वाचम् वाचम् विसृजेत् यज्ञम् यज्ञम् विसृजेत् वाचम् वाचम् विसृजेत् यज्ञम् विसृजेत् यज्ञम् यज्ञम् विसृजेत् विसृजेत् यज्ञम् विवि यज्ञम् विसृजेत् विसृजेत् यज्ञम् वि विसृजेदिति वि सृजेत् यज्ञम् विवि यज्ञम् यज्ञम् विच्छिञ्जाच्छिञ्जाद्वियज्ञम् यज्ञम् विच्छिञ्जात् विच्छिञ्जाच्छिञ्जाद्विविच्छिञ्जादुदि देशूदि देशुच्छिञ्जाद्विविच्छिञ्जादुदि देशु
छिन्द्यादिदिदेशूदिदेशु छिन्द्याच्छिन्द्यादिदिदेशु नक्षत्रेषु नक्षत्रेषूदिदेशु छिन्द्याच्छिन्द्यादिदिदेशु नक्षत्रेषु उदिदेषु नक्षत्रेषु नक्षत्रेषूदिदेशूदिदेशु नक्षत्रेषु व्रतम् व्रतम् नक्षत्रेषूदिदेशूदिदेशु नक्षत्रेषु व्रतम् उदितेष्वित्युत् इदेषु नक्षत्रेषु व्रतम् व्रतम् नक्षत्रेषु नक्षत्रेषु व्रतम् कृणुत कृणुत व्रतम् नक्षत्रेषु नक्षत्रेषु व्रतम् कृणुत व्रतम् कृणुत कृणुत व्रतम् व्रतम् कृणुतेतीति कृणुत व्रतम् व्रतम् कृणुतेति कृणुतेतीति कृणुत कृणुते दिवाचम् वाचमिति कृणुत कृणुते दिवाचम् इति वाचम् वाचमिति दिवाचम् विवाचमिति दिवाचम् वि वाचम् विवाचम् वाचम् विसृजति सृजति विवाचम् वाचम् विसृजति विसृजति सृजति विसृजति यज्ञम् कृतः यज्ञम् कृतः सृजति विसृजति यज्ञम् कृतः सृजति यज्ञम् कृतः यज्ञम् कृतः सृजति सृजति यज्ञम् कृतो वै वै यज्ञम् कृतः सृजति सृजति यज्ञम् कृतो वै यज्ञम् कृतो वै वै यज्ञम् कृतो यज्ञम् कृतो वै दीक्षितो दीक्षितो वै यज्ञम् कृतो यज्ञम् कृतो वै दीक्षितः यज्ञम् कृत इति यज्ञाकृतः वैदीक्षितो दीक्षितो वै वैदीक्षितो यज्ञम् यज्ञम् दीक्षितो वै वैदीक्षितो यज्ञम् दीक्षितो यज्ञम् यज्ञम् दीक्षितो दीक्षितो यज्ञमेवैव यज्ञम् दीक्षितो दीक्षितो यज्ञमेव यज्ञमेवैव यज्ञम् यज्ञमेव अभ्येव यज्ञम् यज्ञमेवाभि एवाभ्याभ्येवैवाभिवाचम् वाचमभ्येवैवाभिवाचम् अभिवाचम् वाचमभ्यभिवाचम् विविवाचमभ्यभिवाचम् वि वाचम् विविवाचम् वाचम् विसृजति सृजति विवाचम् वाचम् विसृजति विसृजति सृजति विविसृजति यदि यदि सृजति विविसृजति यदि सृजति यदि यदि सृजति सृजति यदि विसृजेत् विसृजेत् यदि सृजति सृजति यदि विसृजेत् यदि विसृजेत् विसृजेत् यदि यदि विसृजेत् वैष्णवीम् वैष्णवीम् विसृजेत् यदि यदि विसृजेत् वैष्णवीम् विसृजेत् वैष्णवीम् वैष्णवीम् विसृजेत् विसृजेत् वैष्णवीम् वृषभृशम् वैष्णवीम् विसृजेत् विसृजेत् वैष्णवीम् वृषम् विसृजेदिति विसृजेत् वैष्णवीम् वृषभृशम् वैष्णवीम् वैष्णवीम् वृषमन्वन् वृषम् वैष्णवीम् वैष्णवीम् वृषमनो ृचमन्वन्वृचमृचमनब्रूयात् ब्रूयादन्वृचमृचमनब्रूयात् अनब्रूयात् ब्रूयादन्वनब्रूयाद्यज्ञो यज्ञो ब्रूयादन्वनब्रूयाद्यज्ञः ब्रूयाद्यज्ञो यज्ञो ब्रूयात् ब्रूयाद्यज्ञो वै वै यज्ञो ब्रूयात् ब्रूयाद्यज्ञो वै यज्ञो वै वै यज्ञो यज्ञो वै विष्णुर्विष्णुर्वै यज्ञो यज्ञो वै विष्णुः वै विष्णुर्विष्णुर्वै वै विष्णुर्यज्ञेन यज्ञेन विष्णुर्वै वै विष्णुर्यज्ञेन विष्णुर्यज्ञेन यज्ञेन विष्णुर्विष्णुर्यज्ञेनैवैव यज्ञेन विष्णुर्विष्णुर्यज्ञेनैव यज्ञेनैवैव यज्ञेन यज्ञेनैव यज्ञम् यज्ञमेव यज्ञेन यज्ञेनैव यज्ञम् एव यज्ञम् यज्ञमेवैव यज्ञपुंसकंसम् यज्ञमेवैव यज्ञपुंसम् यज्ञकोंसकंसम् यज्ञम् यज्ञकोंसन्तनोति तनोति संयज्ञम् यज्ञकोंसन्तनोति सन्तनोति तनोति सकोंसन्तनोति दैवीम् दैवीम् तनोति सकोंसन्तनोति दैवीम् ಧನಾದಿ ದೈವೀಂ ಧನಾದಿ ಧನಾದಿ ದೈವೀಂ ಧಿಯಂ ಧಿಯಂ ದೈವೀಂ ಧನಾದಿ ಧನಾದಿ ದೈವೀಂ ಧಿಯಂ ದೈವೀಂ ಧಿಯಂ ಧಿಯಂ ದೈವೀಂ ಧಿಯಂ ದೈವೀಂ ಧಿಯಂ ಮನಾಮಹೇ ಮನಾಮಹೇ ಧಿಯಂ ಧಿಯಂ ದೈವೀಂ ಧಿಯಂ ದೈವೀಂ ಧಿಯಂ ಮನಾಮಹೇ ಧಿಯಂ ಮನಾಮಹೇ ಮನಾಮಹೇ ಧಿಯಂ ಧಿಯಂ ಮನಾಮಹೇ ಧಿಯಂ ಮನಾಮಹೇ ಮ
यज्ञमेवैव यज्ञम् यज्ञमेव तत्तदेव यज्ञम् यज्ञमेव तत् एव तत्तदेवैव तन्मृदयति मृदयति तदेवैव तन्मृदयति तन्मृदयति मृदयति तत्तन्मृदयति सुपारा सुपारामृदयति तत्तन्मृदयति सुपारा मृदयति सुपारा सुपारामृदयति मृदयति सुपारानो नः सुपारामृदयति मृदयति सुपारानः सुपारानो नः सुपारा सुपारानो असदसन्नः सुपारा सुपारानो असद सुपारेति सुपारा नो असदसन्नो नो असद्वशेवशे सन्नो नो असद्वशे असद्वशेवशे सदसद्वश इति दिवशे सदसद्वश इति वश इति दिवशे वश इत्याहाहे दिवशे वश इत्याह इत्याहाहेदीत्याहव्युष्टिम् युष्टिमाहेदीत्याहव्युष्टिम् आहव्युष्टिम् युष्टिमाहाहव्युष्टिमेवैव व्युष्टिमाहाहव्युष्टिमेव युष्टिमेवैव व्युष्टिम् युष्टिमेव वा वैव व्युष्टिम् युष्टिमेव वा युष्टिमिष्टिम् एव वा वैवैवावरुन्धे रुन्धे वैवैवावरुन्धे
అవరుంధే రుంధే వావరుంధే బ్రహ్మవాదినో బ్రహ్మవాదినో రుంధే వావరుంధే బ్రహ్మవాదిన రుంధే బ్రహ్మవాదినో బ్రహ్మవాదినో రుంధే రుంధే బ్రహ్మవాదినో వదంతి వదంతి బ్రహ్మవాదినో రుంధే రుంధే బ్రహ్మవాదినో వదంతి.